सर्वेषां कृते पुनरेकवारं स्वागतम्। अन्तिमसत्रमिदं दिवसस्य अन्तिमे सत्रे भवतां समेषां स्वागतं। सत्रमिदं गीतावधानम् एवं गीतावधानस्य प्रशिक्षणम् इति विषयम् अधिकृत्य अस्माकमेव आचार्याः ये सच्चिदानन्दमूर्तिवर्याः अस्माकं सर्वेषां कृते प्रशिक्षणं यच्छन्ति। सत्रेऽस्मिन् अध्यक्षाः भवन्ति अस्मद् विश्वविद्यालयस्य विशिष्टाद्वैत वेदांत विभागस्य आचार्याः अध्यक्षाः, एवमेव वित्तकोशाधिकारिणः आचार्याः श्री राघवन महोदयाः। तान् सम्प्रार्थये कृपया वेदिकाम् अलङ्कुर्वन्तु इति। एवमेव अस्य विश्वविद्यालयस्य प्रत्येकं कर्मणि पृष्ठभूमौ उपविश्य ये निरन्तरं कार्यं कुर्वन्तः भवन्ति ते भवन्ति अस्माकं तपन् महोदयाः, डॉक्टर तपन कुमार गडाई महोदयाः। एते भवन्ति सांख्य योग विभागस्य सहायक अध्यापकाः। तानपि सम्प्रार्थये कृपया आगच्छन्तु, आसन्दम् अलङ्कुर्वन्तु इति। एवमेव सत्रे अस्मिन् अस्माकं कृते प्रशिक्षणं यच्छन्ति आचार्याः ए सच्चिदानन्दमूर्तिवर्याः। एते भवन्ति शिक्षा विभागे आचार्यपदम् अलङ्कुर्वन्ति, अतः तानपि सम्प्रार्थये अत्र वेदिकाम् अलङ्कुर्वन्तु इति। प्रथममेव अस्माभिः सन्माननकार्यक्रमः क्रियते, अतः अहं सम्प्रार्थये हरियाणास्थ ऋषिहुड् विश्वविद्यालयतः सेंटर फॉर ह्यूमन साइंसेस इत्यस्य निदेशकाः आचार्याः सम्पदानन्दमिश्रवर्याः। तान् सम्प्रार्थये कृपया वेदिकां प्रति आगत्य एतेषां सर्वेषां सम्माननं कुर्वन्तु इति। सत्रस्य अध्यक्षाः भवन्ति आचार्याः श्री राघवन महोदयाः। तेषां सम्माननम् अस्माभिः अस्माकं सम्पदानन्दमिश्रवर्यैः सम्प्रति क्रियते। एवमेव सत्रस्य सञ्चालकाः भवन्ति तपन कुमार गडाई महोदयाः। तेषां सम्माननं एवमेव सत्रस्य वक्तारः भवन्ति आचार्याः ए सच्चिदानन्दमूर्तिवर्याः। तेषामपि सम्माननं वशात् अस्माकम् अध्यक्षैः अन्यत्र गन्तव्यम् अस्ति, अतः प्रथममेव अध्यक्षभाषणं समाप्य एते निर्गच्छन्ति। अतः आचार्यान् सम्प्रार्थये कृपया अध्यक्षभाषणेन अस्मान् सर्वान् अपि अनुगृह्णन्तु इति। नमस्सभाई कार्यान्तरवशात् अन्यत्र गन्तव्यमस्ति, अतः क्षम्यतां। प्रथमम् अध्यक्षभाषणं कृत्वा अनन्तरं भवतां सर्वेषामपि उक्त्वा गच्छामि। वस्तुतः इदानीं भगवद्गीता अवधान समयः भवति। वस्तुतः अत्र किं लिखितम् इत्युक्ते तत्र अभिज्ञायाः नैपुण्यस्य वर्धनम् इति अत्र लिखितमस्ति। तत्र कल्टिवेटिंग कॉग्निटिव मास्टरी इति अवधानसङ्गमे। अनन्तरमपि अत्र ट्रैनिंग यंग माइंड्स इन द डाइवर्स फॉर्म्स ऑफ अवधानम् इति अस्ति। इत्युक्ते युवकानां तु युवमनस्कानां तु तत्र विभिन्नरूपेण अवधानस्य शिक्षणम् इति अस्ति। अत्र वक्तव्यम् अस्ति, तत्र द्वापरयुगे कृष्णः आसीत्, किन्तु अहम् एवं चिन्तयामि कलियुगे अस्माकं कृष्णः आचार्याः सच्चिदानन्दमूर्तिमहोदयाः। यतोहि प्रप्रथमं यावत् सर्वदा अहं तान् दृष्ट्वा कृष्णमिव पश्यामि। यतोहि तत्र भगवद्गीता सर्वे पाठयन्ति, आगच्छतु अहं पाठयामि इति, किन्तु
अवधानम् इति उच्यते किल, एकाग्रता वा भवतु, तत्सर्वं ते कुर्वन्ति। इत्युक्ते ये भगवद्गीतां पठितुम् इच्छन्ति तेषां सर्वेषां तु अवधानशिक्षणम् एतैः दीयते बहुकालात्। इत्युक्ते भारतस्य तत्र सम्प्रदायः अथवा संस्कृतिः वा भवतु, तस्य वर्धनमेव भारतस्य गौरवं भवति। सर्वदा वयं वदामः इतिहास इति रूपेण केवलं फस्ट् वर्ल्ड् वार्, सेकेण्ड् वर्ल्ड् वार् इत्यादिकमेव, तत्सर्वम् इतिहासः नास्ति, हिस्टरी नास्ति। हिस्टरी इत्युक्ते इतिहासः, इतिः आस, एवम् आसीत् इत्यर्थः। तत्र हिस्टरी मध्ये किं स्थापनीयम् इत्युक्ते रामायणमहाभारतमेव स्थापनीयं, न तु फस्ट् वर्ल्ड् वार्, सेकेण्ड् वर्ल्ड् वार्। यदि एकः छात्रः फस्ट् वर्ल्ड् वार् पठति अथवा सेकेण्ड् वर्ल्ड् वार् पठति, हिस्टरी पठति चेत्, यथा हिरोशिमा नागसाकी मध्ये बाम्ब्, आटम् बाम्ब् तत्र पातितं, तथैव अयमपि करिष्यति। किन्तु तथा न करणीयम्। रामायणमहाभारतादिकं पठित्वा तत्र भारतदेशस्य, इदानीं वयं सर्वे जानीमः, 500 वर्षानन्तरम् अयोध्यायाम् इदानीं रामः आगतः। सामान्यविषयं नास्ति एतत्। वस्तुतः अस्माकं पूर्वजैः न चिन्तितमासीत्। इदानीम् अस्माकं भाग्यवशात् रामालयः आगतः। तथा इतः परं सच्चिदानन्दमूर्तिनां तत्र आशीर्वादफलेन बहवः भगवद्गीतां पठन्ति। अनन्तरं ज्ञानवापी मध्ये अपि कृष्णस्यापि आलयः आगमिष्यति इति वयम् अवश्यं पश्यामः। यतोहि भारतदेशस्य गौरवम् एतत्। अवधानक्रिया आङ्ग्लभाषायाम् अस्ति वा? कुत्रापि नास्ति। तेलुगुभाषायाम् अस्ति, संस्कृतभाषायाम् अस्ति। अष्टावधानं वा भवतु, शतावधानं वा भवतु, सहस्रावधानं वा भवतु, द्विसहस्रावधानं वा भवतु, सर्वम् अवधानं भारतीय सम्प्रदाये संस्कृतौ अस्ति। अतः तस्य अवधानस्य रक्षणं भारतदेशस्य रक्षणमिति। वस्तुतः अहम् एवं चिन्तयामि, भारतदेशस्य रक्षणं तु अस्माकं सैनिकाः वर्तन्ते किल, बार्डर् मध्ये भवन्ति। शारीरिकरूपेण अस्माकं देशस्य तत्र रक्षणं कुर्वन्तः सन्ति। किन्तु सम्प्रदायरीत्या के कुर्वन्ति इत्युक्ते संस्कृतज्ञाः एव कुर्वन्ति इति निश्चप्रचम्। यतोहि पश्यन्तु, वेदः नास्ति, इतिहासः नास्ति, पुराणादिकं नास्ति, काव्यादिकं नास्ति इति चिन्त्यते चेत् अस्माभिः किं पठितव्यम् इति आगच्छति। शेक्स्पियर् वा किमपि नास्ति। तेन भारतदेशस्य गौरवं नास्ति। भारतदेशस्य गौरवं भवति वेदः, पुराणानि, शास्त्राणि, सम्प्रदायः अपि। तथा अस्माकं यत् संस्कृतमस्ति तस्य संस्कृतस्य वर्धनं तु भगवद्गीता रूपेण वा, शास्त्ररूपेण वा, अथवा वेदरूपेण वा भवतु। तत्रापि वेदः अहं न जानामि, वेदं न जानामि इत्युक्ते क्लेशः नास्ति, शास्त्रं न जानामि क्लेशः नास्ति। किन्तु भगवद्गीता न जानामि इत्युक्ते तस्य जन्म एव व्यर्थम् इति अहं चिन्तयामि। भवन्तः इदानीं भवन्तः सर्वे प्रायः श्रुतवन्तः इति मन्ये। तत्र इदानीं वाट्सप् मध्ये, फेस्बुक् मध्ये अपि आगतं। भगवद्गीतायाः वैशिष्ट्यं, तत्र इंटरव्यू जातु। तदानीम् एकः बालकः आसीत्, इस्कान् बालकः, भागवत्। तस्य कृते पृष्टवन्तः तदानीं भगवद्गीतायां किमस्ति इति, किमर्थं पठनीयमिति। तदानीं हरे कृष्ण बोलो।
What is the manual? मैन्युवल् विषये उक्तवान्। तदानीं तत्र अस्माकं सर्वेषां तु मैन्युवल् भवति भगवद्गीता इति बालकेनैव उक्तं, न तु अस्माभिः। वस्तुतः भगवद्गीता इत्युक्ते ये वृद्धाः भवन्ति ते एव पठन्ति इति नास्ति। भगवद्गीता बालकाः पठन्ति चेत् अवश्यं भारतदेशस्य औन्नत्यं वर्धते इति अहं चिन्तयामि। तदर्थम् अहं सर्वदा, यतोहि मम अनुजः भवति, तथापि यदि आचार्यान् तत्र सच्चिदानन्दमूर्ति महाभागानां पश्यामि चेत् विद्यापीठस्य विश्वविद्यालयस्य गौरवम् एतैरेव वर्धते इति अहं सर्वदा चिन्तयन् अस्मि। तदर्थं भगवद्गीता डिपार्ट्मेण्ट् एकं स्थापनीयं, तत्रापि अवधानशिक्षणमपि प्रारम्भनीयं, तदपि एतैः एव कर्तव्यम् इति मम मनीषा अस्ति। यदा कदापि तत् सर्व अवश्यं भविष्यति इति विश्वस्य एतद् अवकाशं दत्तवद्भ्यः सर्वेभ्यः धन्यवादं वितीर्य विरमामि, विस्तरामि। हाँ, मैं आपको एग्जाम्पल समझाता हूँ। अगर हम कहीं बाहर जाते हैं, वहाँ से इलेक्ट्रॉनिक टॉयलेट जाते हैं, उसके साथ एक मैनुअल मिलती है। उस मैनुअल में लिखा है इस टॉय को कैसे यूज करें। ऐसी भगवद्गीता हमारी जीवन की मैनुअल है। भगवद्गीता हमें सिखाती है ये जीवन में कैसे जीना चाहिए। इसलिए भगवद्गीता हमारी जीवन की मैनुअल हुई ना। भगवद्गीता ही हमारा मैनुअल है। एवं सः बालकः उक्तवान् इत्युक्ते अस्माभिः किं करणीयम्, अवश्यम् अध्ययनं करणीयमिति उक्त्वा विरमामि। धन्यवादाः। धन्यवादः सर्। भगवद्गीता विषये अस्माकम् अध्यक्षपादाः अत्र प्रूफ् रूपेण एव प्रदर्शितवन्तः, अस्मान् उद्बोधितवन्तः इति कारणात् तेषां कृते अशेष धन्यवादाः प्रणमनश्च वितनोमि। ओं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं श्रीकृष्णं वन्दे जगद्गुरुम्। अस्माकं प्रथमगुरुः भवति श्रीकृष्ण एव, तदर्थं जगतः गुरु भवति श्रीकृष्ण। एकं पद्यं मम मनसि अस्ति। मुरली मनोहर गोविंद दामोदर, मुरली मनोहर गोविंद दामोदर, नमामि कृष्णं भजामि कृष्णं, नमामि कृष्णं भजामि कृष्णं। किमर्थमिति चेत् अस्माकं जे भगवद्गीता अवधानिनः भवन्ति ते सच्चिदानन्दमूर्ति महोदयाः भवन्ति। सत् चित् आनन्दस्वरूपाः कृष्णस्वरूपाः इति कारणात् एते भवन्ति गोविन्दसदृशाः, तदनन्तरं मनोहरसदृशाः, मुरलीसदृशाः इति मम कथनस्य तात्पर्यम् अस्ति। एवमेव अस्य कार्यक्रमस्य दुर्लभाः भवन्ति संयोजकाः। सर्वे तु कार्यं कुर्वन्ति, परन्तु यः संयोजकः भवति सः दुर्लभः एव भवति। तदर्थम् अत्र संयोजकौ द्वौ, सम्पदानन्द मिश्र महाभागाः, तदनन्तरम् अत्र सच्चिदानन्दमूर्ति महाभागाः। तत्र सम्पदः, अत्र सत्-चित् आनन्दस्वरूप स्वयं कृष्णः। तर्हि संयोजकौ द्वौ संयोजकौ तेषां कृते अपि मत्पक्षतः, कार्यक्रमपक्षतः, विश्वविद्यालयपक्षतश्च प्रथमे सुस्वागतं स्वागतं च वितनोमि। एवं प्रकारेण अत्र द्वौ सहसंयोजकौ अपि स्तः। योगविभागस्य आर् लक्ष्मीनारायण महाभागाः तथा शिक्षा विभागस्य डॉक्टर वैष्णवी मैडम महाभागाः। तेषां कृते तासां कृते च स्वागतं सुस्वागतं वितीर्य इदानीम् अस्माकम् अवधान कला संगमे ये अवधानिनः भवन्ति, भवन्तः चिन्तयन्तु श्रीमद् भगवद्गीतायाः प्रथम श्लोके एव धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुजुश्चव
मामकाः पाण्डवाश्चैव किम् अकुर्वत संजय। अत्र तु भगवद्गीतायाः सारांशः अस्ति एकस्मिन् श्लोके प्रथमचरणे एव। किम् उपदेशः किम् अस्ति? क्षेत्रे क्षेत्रे धर्मं कुरु इति। तर्हि क्षेत्र नाम अत्र शरीरं। प्रत्येकस्मिन् शरीरे किं कर्तव्यम् इति चेत् यत्र कुत्रापि भवतु कायसा मनसा और वाचा धर्म कार्यम धर्म कर्म एव करणीयम कार्यमेव करणीयम इति भगवद्गीता सदा सर्वदा एव प्रदर्शयति। और तस्मिन् मार्गे एव अस्माकं सच्चिदानन्दमूर्ति महाभागाः गच्छन्ति। न तु वा भगवद्गीता अवधानं तत्र 700 श्लोकाः तत्र अक्षरशः कुत्र किम् अस्ति संख्या अपि कुत्र कस्मिन् अध्याये का संख्या सर्वं वक्तुं सामान्याः कदाचित् वक्तुं न पारयन्ति। तर्हि एते असामान्याः एव भवन्ति मम कथनस्य तात्पर्यमस्ति। न तु वा अवधानकला इदानीं पश्यन्तु एते अस्माकं सम्मुखे अपि सन्ति। किमपि वा तत्र चित्रं कुर्वन्तु एक्स वाई जेड किमपि वा भवतु तत्र किमपि किमपि कृत्वा एव चित्रं कृतवन्तः। तर्हि कला नाम एते सामान्याः न भवन्ति। एते एव देवाः। वयं तु देवगणाः के इति चित्रे एव वयं पश्यामः, परन्तु वास्तविक कलियुगे यदि सन्ति एते एव देवसदृशाः भवन्ति इति कारणात् एतेषां कृते मम प्रणामाञ्जलि वितीर्य इदानीम् अहम् अनुरुन्धे अस्माकं ये सन्ति सच्चिदानन्दमूर्ति महाभागाः अद्यतन सत्रस्य मुख्याः ते तेषां कार्यं प्रारम्भं कुर्वन्तु इति। नमस्ते भाई। चित्रं देहि विदेह राजनगरे धात्रे तलात् कन्यका जायन्ते किरणाथ तत्र हि मया चित्राति चित्रं कृतं साकेते खलु पायसान्नत्य बला प्रादुर्भवं त्यर्भकाः सीताराम विनोद भाषणमिदं पायाद पायज्जगत्। नमस्ते भाई। एवं सेंटर फॉर ह्यूमन एक्सीलेंस एवं सेंटर अवधान संगमा एवं राष्ट्रीय संस्कृत विश्वविद्यालय कोलाबरेशन मध्ये अवधान संगमा सीरीज 2 तत्र अस्मिन् कार्यक्रमे एवं मत्कृते अवकाशं दत्तवद्भ्यः संयोजकेभ्यः एवं संपदानन्द आचार्य संपदानन्द मिश्र महोदयेभ्यः एवं अन्येभ्यः सर्वेभ्यः अपि आदौ अहं प्रणम्य इदानीं वस्तुतः अस्य कार्यक्रमस्य प्रधान उद्देश्यमस्ति तेषां मनसि प्रधान आशयः एवं वर्तते। अवधान संगम सीरीज 1 जातमस्ति, अवधान संगम सीरीज 2 यथा बाहुबली 1 बाहुबली 2 द्वयमपि सूपर् हिट् एव, परन्तु एतद् बाहुबली तत्रैव स्थगितं, परन्तु अस्माकं तु अनुस्यूततया अविरतरूपेण अग्रे गच्छति। अवधान संगम सीरीज 3 अवधान संगम सीरीज 4 भविष्यति, यतः तेषां मनीषा अस्ति एतेषाम् औट्पुट् अपेक्षते इति। गतपर्याये तावत् 10 प्रकारक अवधानानां प्रदर्शनम् अस्माभिः अत्र कृतं विश्वविद्यालये। भवन्तः सर्वेपि प्रेक्षकरूपेण दृष्टवन्तः, आनन्दमपि प्राप्तवन्तः। अस्मिन् पर्याये तेषां चिन्तनमासीत् वयं केवलं प्रदर्शनमेव किमर्थं छात्राणां कृते प्रारम्भ प्रशिक्षणमिति। प्रारम्भ प्रशिक्षणं दद्मः चेत् छात्राः जानीयुः तत्रत्य कौशलानि कानि कौशलानि भवन्ति, कथं ते वयम् अभ्यस्तुं शक्नुमः, कथं वयं ज्ञातुं शक्नुमः, कालान्तरे कथं वयम् उपयोगं कर्तुं शक्नुमः इति तेषां मनीषा। अत एव तेषां या आकांक्षा वर्तते आकांक्षायाः पूरणार्थं पुनः अयं कार्यक्रमः अस्मिन् विश्वविद्यालये आयोजितः बहु अल्पेव समये। अतः इतोपि अवधान सीरीज 3 अपि अचिरादेव एवं तदपि भविष्यति। तर्हि अत्र तावत् बहवः कार्यक्रमाः अत्र आयोजिताः। तेषु अद्यतन अस्मिन् दिने गीतावधान प्रशिक्षणं प्रारम्भ प्रशिक्षणं कथमिति तत् कथनात् पूर्वम् अहं किञ्चित् प्रायः अधिकाः तेलुगु छात्राः सन्ति, मध्ये मध्ये तेलुगु भाषायाः अपि प्रयोगं करोमि। केचन तत्र एवं अन्ये छात्राः अपि सन्ति, ते अवगच्छन्ति, तेलुगु भाषाम् अवगच्छन्ति। तत्र अवधानं नाम चित्तैकाग्रम् अवधानं, चित्तस्य एकाग्रतरूपेण स्थापनम् अवधानं। तत्र तेलुगु भाषायाम् अवधानस्य अन्यदेकं लक्षणम् उक्तं, विषयभारं विवेचनसारं विद्युन्मय चमत्कारम् अवधानम् इति। विषयभारं विवेचनसारं विद्युन्मय चमत्कारं, त्रीणि पदानि तत्र प्रयुक्तानि वर्तन्ते। विषयस्य भारः भवति, एका समस्या दीयते चेत् समस्या सामान्या न भवति। यः मेडसानि महोदय उक्तवन्तः इलियाना समन्ता त्रिषा इति त्रीणि पदानि दत्त्वा कस्यापि लङ्कादहन वर्णनं वा कुर्वन्तु इति। नाम विषयस्य भारः भवति। तर्हि तदानीम् अवधानी कथं चिन्तनं करोति,
तेषां समयस्फूर्ति कथं भवति, कथं तेषां पदानां तत्र प्रयोगं करोति, तत् विषयस्य भारः भवति। एकः अवधाने पृष्टं, मशकदशनमध्ये वर्णा सञ्चरन्ति समस्या दत्ता। तदानीम् अस्माकं गुरवः द ग्रेट् तिगुळ्ळशीर्म महोदयः विपुलरहितदेशे श्रीरवीन्द्रप्रदेशे द्विशतसुखविमान्यां सञ्चरन्ति इति चित्तं मशकदशनमध्ये वर्णा सञ्चरन्ति। अतः तदनुगुणं तत्र विषयस्य उपस्थापनं करणीयं। पुनः विवेचनसारं नाम तस्य कान्सेप्ट् किमस्ति, किं विवेचनं, तदानीं कथं तेषां प्रयोगः तत्र कथं करणीयः इति ते एवं कुर्वन्ति। एकवारम् आभारतम् आगच्छेत् इति एका समस्या दत्ता। तदानीं समयस्तेषां कथं चिन्तनं करणीयमिति विचिन्त्य सर्वेषां राष्ट्राणां नामानि स्वीकृत्य एकस्य श्लोकरचनां कृतवन्तः। कर्णाटान्ध्र बीहार तामिल महाराष्ट्रोक्त कैरल्यभूः गुजरातोत्तर मध्य सिक्किम मणिपुर पंजाब अस्साम राजस्थान सुमेघ नाग हिमवत् कश्मीर वंगोरिस्सा गोवादि त्रिपुरा मिजोरम दिल्ली राष्ट्रं भजे भारतमिति भारतस्य वर्णनं कृतं। तद् अवधानिनः पटुत्वं भवति तत्र, तद् ग्रेट्नेस् इति वयं वदामः। अनन्तरं विद्युन्मय चमत्कारं, केवलं विषयभारम् एवं विवेचनसारं भवति पर्याप्तं न भवति, तत्र चमत्कारसहितं स्यात्। तर्हि चमत्कार उत्पादनमपि करणीयं। यथा इदानीं पद्यरचना एषा जडेजा जडेजा इति उक्त्वा लङ्कादहन वर्णनं कुर्वन्तु, एषा जडेजा निकटाभ्यन्य एवं रूपेण कृतम्। एकः समस्यां दत्तवान्, सर्वं पद्यं तावत् इकारमेव स्यात्, वर्णाः वर्तन्ते सर्वत्र इकारमेव स्यात् इति। ई गानं भाई भाई मधुरम् इति एवं पद्यरचना कृता। ई गानं भाई भाई मधुरम् ఈల పాటలు ఏవం రూపేణ తత్ర విద్యున్మయ చమత్కారమపి ఉత్పాదయంతి। తదేవ అవధానస్య ప్రధాన లక్షణం భవతి। తత్ర యః కులపతి మహోదయ ఉక్తవంతः తత్ర ప్రకారः స్మృతి సంబద్ధ అవధానాని ఏవం ప్రజ్ఞా సంబద్ధ అవధానాని ఏవం రూపేణ ప్రతిభా సంబద్ధ అవధానాని। ఇదాनीं స్మృతి సంబద్ధ అవధానేషు తావత్ ఏకం గ్రంథం ఆధారీకృత్య తత్ర సంస్కృత సాహిత్ये బహవः గ్రంథాः వర్తంతే। అस्य కార్యక్రమस्य ఉద్దేశమపి తథైవ। भवन्तः स्मृति संबद्ध अवधानं कर्तुं शक्नुवन्ति। ये छात्रस्तरे ये छात्राः वर्तन्ते ते सर्वेपि स्मृति संबद्ध अवधानं कर्तुं ते प्रभवन्ति। तथा तत्र एवं औन्नत्यमपि वर्तते। स्मृति संबद्धं नाम मेमोरी संबद्धम् अवधानानि। एकं ग्रन्थं वयं पठामः, वस्तुतः संस्कृत साहित्यस्य एतदेव महत्त्वं वर्तते। अस्माकं ऋषयः अस्माकं मुनयः बहु वैज्ञानिकं प्रदर्शितवन्तः ग्रन्थरचनाव सन्दर्भे। आदौ मन्त्रम् आधारीकृत्य ग्रन्थरचनां कृतवन्तः वेदान्। अनन्तरं किं कृतवन्तः, सूत्राणि स्वीकृत्य दर्शनादिकम् एवं रचितवन्तः। अनन्तरं किं कृतवन्तः, श्लोकरूपेण काव्यानां वा नाटकानां वा एवं रचनां कृतवन्तः। किमर्थं, तत्र मननात् त्रायते इति मन्त्रः, तदेकं वैज्ञानिकम् एकं तत्र फार्मुला इति वयं वदामः आङ्ग्लभाषायां, तथा तेषां चिन्तनम्। एकस्मिन् मन्त्रे सूक्ष्मरूपेण स्थूलरूपेण तत्र एवं वर्णितं भवति विषयः। तथैव अनन्तरं सूत्ररूपेण, सूत्रस्य लक्षणं भवन्तः जानन्ति, तदेकमेकं फार्मुला। अनन्तरं किं जातं, श्लोकरूपेण आनीतवन्तः। यदि एकम् अष्टादशपुराणे एकम् अनुष्टुप् श्लोके निक्षिप्तमस्ति मद्वयं बद्वयं तदेकं वैज्ञानिकम्। अतः तेषां चिन्तनं वैज्ञानिकमासीत्, अस्माकं ऋषीणां चिन्तनं। तर्हि अस्माकं प्राचीनकाले बाल्यकाले एव तत्र व्याकरण ग्रन्थान् वा अष्टाध्यायी भवतु, नो चेत् रामायणं भवतु, महाभारतं भवतु, आरम्भे सर्वं कण्ठस्थं कारितवन्तः। कालान्तरे किमर्थं, तद् यदि मनसि भवति, मस्तिष्के भवति चेत् तेषाम् उपयोगः भवति इति। तद् स्मृति सम्बद्ध अवधानेषु एवं अन्तर्भवति। प्रज्ञा सम्बद्ध सम्बद्धेषु नेत्रावधानं, गणितावधानं, घण्टावधानं, यत्र यत्र प्रज्ञा सम्बद्धं भवति तत्सर्वं प्रज्ञा सम्बद्धं। प्रतिभा नाम इदानीं यथा सहस्रावधानं शतावधानं यद् भवति तद् प्रतिभा सम्बद्ध अवधानेषु अन्तर्भवति। सम्प्रति यदि गीता अष्टावधानं कथं वयं कर्तुं शक्नुमः, तद् स्मृति संबद्ध अवधानेषु अन्तर्भवति। तत्र तदेव आरम्भे तावत् एकस्य ग्रन्थस्य तत्र विद्यमान श्लोकान् वा सूत्राणि वा नो चेत् मन्त्रान् वा आदौ अस्माभिः कण्ठस्थं करणीयं सम्पूर्णम्। उदाहरणार्थम् इदानीम् अत्र योगछात्राः बहवः वर्तन्ते। योगसूत्रे प्रायः 193 वा 198 वा 195 सूत्राणि सन्ति। भवन्तः यदि अद्यारभ्य यदि उपविशन्ति चेत् मासद्वयाभ्यन्तरे भवन्तः सर्वाणि सूत्राणि कण्ठस्थं कर्तुं शक्नुवन्ति।
అస్తు సార్ వయం కంఠస్థం కృతవంతః, మేము కంఠస్థం చేశాం. మరి అందులో అవధానం ఎలా చేయాలి? మేము అవధానం చేయడానికి కారణం ఏంటి అంటే అందులో మనం కొన్ని టెక్నిక్స్, కొన్ని సోపానాల్ని మనం ఎంచుకోవాలి. నేను భగవద్గీత అవధానం చేసేటప్పుడు యదాహం భగవద్గీత అవధానం కర్తుం ఉద్యుక్తోస్మి తదాని మమ గురవః ఏవం తత్ర సోపానానాం రచనాం ఏవం తే కృతవంతః. కథం తత్ర నామ తత్ర ఇది శక్యతే చేత్ భవంతః లిఖन्तు సంఖ్యాదర్శనం తత్ర తేషాం వివరణం దదామి. కథం తేషాం ప్రయోగः భవంతः यत्र भवन्तः కంఠస్థం కుర్వంతి తేషాం భవంతः ప్రయోగం కర్తుం శక్నువంతి. తత్ర సంఖ్యాదర్శనం, శ్లోకదర్శనం. तत्र श्लोकदर्शन संदर्भे भवन्तः सूत्रदर्शनम् इति स्थापयितुं शक्नुवन्ति योगछात्राः. एवम् अक्षरदर्शनं, विलोमपठनम्, अखण्डपठनम्, अप्रस्तुतप्रसङ्गः, श्लोकसङ्ख्या, अत्र सूत्रसङ्ख्या इति भवन्तः स्थापयितुं शक्नुवन्ति. अप्रस्तुतप्रसङ्गः एवं रूपेण तत्र अष्टप्रक्रियाः इति वर्तन्ते, चिन्तनं कुर्वन्तु. तर्हि तत्र कथं तेषाम् अभ्यासः करणीयः, ఎలా మనం దాని అభ్యాసం ఎలా చేయాలి అంటే ఇప్పుడు మొట్టమొదటిగా ఒక గ్రంథాన్ని, ఉదాహరణకు భగవద్గీత ఉంది. భగవద్గీతలో ఉన్నటువంటి మొత్తం 700 శ్లోకాన్ని మొట్టమొదటిగా మనం కంఠస్థం చేయాలి. కంఠస్థం మనకు స్మృతి స్తరము, అవబోధ స్తరము, చింతన స్తరము అని 3 రకాల స్తరాలు ఉన్నాయి. ఈ కంఠస్థీకరణం అనేటువంటిది బాల్యకాలంలో గనక మనం ప్రారంభించినట్టయితే చాలా గొప్ప వరం. ఎందుకంటే బాల్యే కూసుమా విద్య అని అంటారు కాబట్టి బాల్యకాలంలో మనం ఏది చదివినా అది చిరస్థాయిగా ఉంటుంది. కాబట్టి బాల్యకాలంలో దాని గనక మరి ఈ వయసులో మనం ఎలా కంఠస్థం చేసుకోవాలి? ఇదాनीम् अस्माकं किं भवति नाम टेक्नालजी यदा वर्धितमस्ति तदा अस्माकं स्मृतिशक्तेः नाशः अपि जातः. यतः पूर्वं तावत् अस्माकं मातुः संख्या, पितुः संख्या, सर्वेषां मोबाइल नंबर्स् अस्माकं मस्तिष्के भवति स्म. सम्प्रति स्वस्य मोबाइल नंबर अपि वयं ज्ञातुं न शक्नुमः. आगामिनि काले किं भवति न जाने. यदि भवतः नाम इति कथने सति वयं शिरसि एवं संस्थाप्य मम नाम इति किञ्चित् विचिन्त्य एवं वदामः प्रायः. यतः तथा टेक्नालजी वयं प्रयोगं कुर्वन्तः स्मः. यावत् पर्यन्तं वयम् एवं स्मृतिशक्तेः यदि यदि मस्तिष्कमस्ति तेषां तस्य प्रयोगः अस्माभिः करणीयः वस्तुतः. तदर्थमेव बाल्यकाले सर्वं कंठस्थं करणीयं यत्किमपि भवतु. तर्हि आदौ कंठस्थं कुर्मः एकस्य ग्रन्थस्य, योगसूत्रं वा भवतु, भगवद्गीता भवतु, नो चेत् इदानीम् अभिज्ञा अस्ति, स सर्वम् अमरकोशं सा कंठस्थं कृतवती, त्रिकाण्डत्रयं. तथा एकस्य ग्रन्थस्य सम्पूर्णं कंठस्थीकरणम् अस्माभिः करणीयम्. अनन्तरं किं करणीयं तर्हि अस्मिन् वयसि कथं सर् कंठस्थीकरणं यदि वयं कंठस्थं कुर्मः बुद्धो न भवति, मस्तिष्के न भवति, कथमिति. तर्हि तत्र कश्चन उपायः वर्तते. अस्मिन् समये 10 श्लोकान् वयं कंठस्थं कर्तुं न शक्नुमः. यदि कंठस्थं कुर्मः दिनद्वयानन्तरं तद् पुनः गच्छति. तर्हि किं करणीयं? तत्र पारायणविधिः इति अस्माकं ऋषयः उक्तवन्तः. पारायणविधि द बेस्ट् टेक्निक्. पारायणविधि परम् अयनं पारायणं, कश्चन श्रेष्ठमार्गः पारायणस्य. कथं पारायणं नाम उदाहरणार्थं 195 सूत्राणि भवन्तः कंठस्थं कुर्वन्ति. तर्हि कंठस्थं कुर्वन्ति 10 दिनानन्तरं यदि वयं पृच्छामः पुनः यदि स्मृतिपते नायाति. तर्हि किं करणीयं? प्रतिदिनम् अस्माकं दैनन्दिनजीवने तद् अस्माभिः स्थापनीयं. प्रार्थनारूपेण वा प्रातःकाले यदा वयं स्नानं कुर्मः प्रतिदिनम् आवृत्ति करणीयं. तस्य नाम पारायणम् अवश्यं करणीयम्. अहं प्रमाणेन अहं मम मनसा वाचा कर्मणा वदामि. अहं प्रतिदिनं स्नात्वा, यदा अहं प्रतिदिनं स्नात्वा एकम् अध्यायम् अवश्यं दृष्ट्वा वा अदृष्ट्वा वा इदानीं पठामि. मम पितृपादाः उक्तवन्तः, तद् इदानीं कंटिन्यू कुर्वन् अस्मि. अत एव मम मस्तिष्के इदानीं भगवद्गीता वर्तते. यदि भवन्तः, अहं तत्र औन्नत्यं न प्रदर्शयामि, यदि भवन्तः इदानीं प्रष्टुमिच्छन्ति पृच्छन्तु. तत्र याः प्रक्रियाः वर्तन्ते प्रक्रियानुगुणं भवन्तः पृच्छन्ति चेत् वक्तुं शक्नोमि. तत्र कारणं किं नाम प्रतिदिनम् एकम् अध्यायम् अवश्यं दृष्ट्वा वा अदृष्ट्वा अहम् अवश्यं पठामि. यदि भवन्तः अपि अस्मिन् वयसि यत्किमपि ग्रन्थं भवन्तः कंठस्थं कुर्वन्ति चेत् कृपया भवन्तः प्रतिदिनं तस्य ग्रन्थस्य पारायणं कुर्वन्तु. वयं चिन्तनं कुर्मः, सर् रात्रौ अहं करोमि, नो चेत् एकस्मिन् सप्ताहे एकस्मिन्नेव दिने अहं सम्पूर्ण योगसूत्राणां पठामि. तत् कालान्तरे न भवति. यावत् पर्यन्तं नित्यकर्मसु तद् न स्थापयामः, एकस्मिन् सप्ताहे एकवारम् इति वयं चिन्तनं कुर्मः, तद् न भवति.
प्रतिदिनं नित्यकर्मसु यदि भवन्तः तद् स्थापयन्ति चेदेव आजीवनं भवद्भिः यत् कण्ठस्थीकृतं तद् तिष्ठति, नो चेत् कालान्तरे अवश्यं तद् नश्यति। एतत्तु प्रधान तत्र उपायः, अत एव बहुकालं यावत् तत् तथैव तिष्ठति एवं। तर्हि तत्र संख्यादर्शनं श्लोकदर्शनं कथं तेषां कथं प्रक्रियाणां प्रयोगः भवति नाम, तत्र उदाहरणार्थं श्लोकदर्शनम् अस्ति। सम्पूर्ण भगवद्गीतायां 700 श्लोकाः वर्तन्ते। तत्र प्रक्रियायाः स्वरूपं कथं भवति नाम, पृच्छकः यः भवति सः श्लोकस्य आदिमपादं पृच्छति। धर्मक्षेत्रे कुरुक्षेत्रे इति पृच्छति। तर्हि मया किं क्रियते, सम्पूर्णश्लोकम् अहम् एवं सम्पूर्ण धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः इति सम्पूर्णश्लोकम् अहं पूरयामि। तद् श्लोकदर्शनं नाम श्लोकस्य आदिमपादं पृच्छकः पृच्छति। योगसूत्रेपि तत्र सूत्राणि बहु वर्तन्ते खलु, आदिमपदं यः कोऽपि पृच्छति चेत् अन्य सर्वं भवन्तः वक्तुं शक्नुवन्ति। अनन्तरं द्वितीय प्रक्रिया अस्ति वर्तं संख्यादर्शनं। संख्यादर्शनं नाम उदाहरणार्थम् अध्यायसङ्ख्या एवं श्लोकसङ्ख्या यदि पृच्छति चेत् अवधानी महोदयः तस्य एवं समाधानं ददाति। उदाहरणार्थं द्वितीयाध्याये 27 श्लोकः कः, द्वितीयाध्याये 47 श्लोकः कः, नो चेत् 50 श्लोकः कः, अध्यायस्य संख्या एवं अध्याये विद्यमान श्लोकसङ्ख्या पृच्छकः पृच्छति। योगसूत्रेषु अपि विभूतिपादः एवं समाधिपादः वर्तते। पादस्य नाम उक्त्वा तत्र 15 सूत्रं किम् इति वदति चेत् भवन्तः वक्तुं शक्नुवन्ति। तद् भवति संख्यादर्शनम्। यदि भवतां तत्र मोबैल् किमपि अस्ति चेत् भवन्तः मध्ये मध्ये प्रष्टुं शक्नुवन्ति, यत्र भवन्तः उदाहरणरूपेण। अनन्तरं तत्र अक्षरदर्शनम्। अक्षरदर्शनं किञ्चित् काठिन्यं भवति। अत्र कथं प्रक्रिया भवति नाम, అధ్యాయ సంఖ్య అంటే అధ్యాయము సంఖ్య పేరు చెప్పాలి, అధ్యాయంలో శ్లోకం, శ్లోకంలో ఉండేటువంటి పాదం, పాదములో ఉండేటువంటి సంఖ్య, అంటే దీనికి ఛందస్సు జ్ఞానం కూడా ఉండాలి పృచ్ఛకునికి. ఎలా అంటే 3వ అధ్యాయంలో 5వ శ్లోకంలో 3వ పాదంలో 4వ అక్షరం, 3వ అధ్యాయంలో 5వ శ్లోకంలో 3వ పాదంలో 4వ అక్షరం. ఎవరైతే పృచ్ఛకుడు అడుగుతాడో అతనికి ఆ జ్ఞానం కూడా ఉండాలి. ఒక పాదానికి ఎన్ని అక్షరాలు ఉంటాయి, అనుష్టుప్కి అయితే 8 అక్షరాలు ఉంటాయి, అలా ఆ పాదాన్ని అతను కౌంట్ చేసుకొని అలా అడగాలి. అవధాని కూడా ఎవరైతే అవధానం చేస్తారో తొందరపడకుండా కొంచెం ఆలోచన, అదే చిత్తేకాగ్రం అవధానం. అతను అడిగినటువంటి ప్రశ్న మొట్టమొదటిగా సరిగా వినాలి. విన్న తర్వాత అధ్యాయ సంఖ్య అంటే మన మనసు అక్కడికి వెళ్ళిపోవాలి. శ్లోక సంఖ్య వెంటనే అక్కడ 5వ శ్లోకానికి మన మనస్సు వెళ్ళిపోవాలి. శ్లోకంలో ఉండేటువంటి 3వ పాదంలో ఎన్ని అక్షరాలు ఉన్నాయి అని మన మనస్సులో ఆ ప్రశ్నకు మన సమాధానాన్ని కన్ఫర్మ్ చేసుకున్న తర్వాతనే ఆ ప్రశ్నకు మనం సమాధానం చెప్పాలి. ఎందుకంటే సభా మర్యాద అనేటువంటిది కూడా ఉంటుంది కాబట్టి వెంటనే అడిగిన మరుక్షణం చెప్పాల్సినటువంటి అవసరం లేదు. ఎందుకంటే విషయ భారం వివేచన సారం విద్యున్మయ చమత్కారం ఏదదు అంశత్రయం అస్మాభిః మనసి సర్వదా స్థాపనీయం. అలా అడిగిన అది చాలా కఠినమైనటువంటిది. అలాగే యోగ సూత్రాలు అమరకోశం కానివ్వండి లేదా వేరే ఏ గ్రంథమైనా అక్షర దర్శనం అంటే ఆ సూత్రము ఎన్నవ సూత్రము, ఆ సూత్రంలో ఎన్ని అక్షరాలు ఉన్నాయి, ఎన్నవ అక్షరం అడుగుతున్నాడు. ఇలా ఆ యొక్క అక్షర దర్శనం అనేటువంటి ప్రక్రియను మనం నిర్వహించుకోవచ్చు. తర్వాత విలోమ పఠనం. విలోమ పఠనం అంటే ఆరోహణ అవరోహణ క్రమం. ఇప్పుడు ధర్మక్షేత్రే కురుక్షేత్రే అనే శ్లోకాన్ని విలోమ పఠనంగా చదవాలి అంటే 4వ పాదము 3వ పాదము 2వ పాదము 1వ పాదం, ఇది అవరోహణ క్రమం. ఆరోహణ క్రమం అంటే 1 2 3 4 4 3 2 1. ఉదాహరణార్థం కిమకుర్వత సంజయ మామకా పాండవాశ్చైవ సమవేతాయుత్సవ ధర్మక్షేత్రే కురుక్షేత్రే అంటే 4వ పాదము 3వ పాదము 2వ పాదం 1వ పాదం. అలా అంటే ప్రతి శ్లోకాన్ని భగవద్గీతలో ప్రతి శ్లోకాన్ని కూడా విలోమంగా చదవడం అంటే ఆరోహణ అవరోహణ క్రమంలో చదవడం. ఇదంతా ఎప్పుడు వస్తుందంటే ఎప్పుడైతే నువ్వు శ్లోకాన్ని స్పష్టంగా కంఠస్థం చేస్తావో, ఎప్పుడైతే ఒక అధ్యాయాన్ని నువ్వు ఖచ్చితంగా కంఠస్థం చేసి పారాయణంలో పెడతావో అప్పుడు ఈ అక్షర దర్శనం అనేటువంటిది, ఈ విలోమ పఠనం అనేటువంటి ప్రక్రియను నువ్వు నిర్వహించడానికి వీలుగా ఉంటుంది. అందుకని తెలుగులో అంటారు అన్నది అనొద్దు, ఉన్నది తీయొద్దు, లేది పెట్టొద్దు అంటారు. అంటే శ్లోకం చదివి మా గురువు గారు చెప్పేవారు, శ్లోకం చదవాలంటే ఎలా చదవాలి అంటే అన్నది అనొద్దు, ఉన్నది తీయొద్దు, లేది పెట్టొద్దు. అస్తుత్తరస్యం అంటే అక్కడ అన్నది అనొద్దు, అస్తుత్ అనకూడదు. అస్తుత్తరస్యాం దిశి దేవతాత్మ అని చెప్పాలి. ఉన్నది తీయొద్దు, కాళిదాస్ ఏం చెప్పాడు అది చెప్పాల్సిందే ఖచ్చితంగా. లేనిది పెట్టొద్దు, నీ సొంత ప్రయోగం అక్కడ చేయకూడదు. అన్నది అనకూడదు, ఉన్నది తీయకూడదు, లేనిది చేర్చకూడదు. ఇదే పఠన కౌశలం.
పఠనకౌశలం నామ కిమపి నాస్తి ఏతదేవ అంశత్రయం. అతః విలోమ పఠనంలో కూడా ఈ కాన్సన్ట్రేషన్ మనకు ఉండాలి. ఒక శ్లోకాన్ని స్పష్టంగా నువ్వు నేర్చుకొని ఉండాలి. అందుకని ఏక శబ్ద సుప్రయుక్త స్వర్గే లోకే కామదుగ్భవతి. అతः ఏకమేవ శ్లోకం భవాన్ పఠ పరంతు సమీచీనతయా తద్ కంఠస్థం కరోతు. అనంతరం భవతి అఖండ పఠనం. అఖండ పఠనం నామ తత్ర నాన్ స్టాప్ రీడింగ్ ఇది వయం వదామः, అవిరత శిక్షణం ఇది వయం వదామः. అంటే నాన్ స్టాప్ అంటే ఒక శ్లోకాన్ని ఆరంభిస్తాడు పృచ్ఛకుడు. ఎలా అంటే వాసాంసి జీర్ణాని యథా విహాయ. అప్పుడు అవధాని ఏం చేస్తాడంటే అఖండం అంటే నాన్ స్టాప్ గా ఒక 50 శ్లోకాలు కానివ్వండి 60 కానివ్వండి మొత్తం భగవద్గీతను కూడా అలా చదువుకుంటూ వెళ్ళాలి. ఇది ఎప్పుడు వస్తుంది ఈ శక్తి అంటే ఎప్పుడైతే నువ్వు ప్రతిరోజు పారాయణం చేస్తావో, పారాయణం చేయడం వల్ల ఆ శ్లోకం తర్వాత వచ్చే శ్లోకం ఏంటి, యోగ సూత్రాలు కూడా అలాంటి ఏ గ్రంథమైనా పారాయణం చేయడం వల్ల ఈ అఖండ పఠనం అనేటువంటి ప్రక్రియను మనం చక్కగా అంటే 10 శ్లోకాలు చదవచ్చు, 100 శ్లోకాలు కూడా మనం అఖండ పఠనం అనేటువంటిది చేయవచ్చు. అయితే ఇక్కడ మనకు సందేహం వస్తుంది, ఏం సార్ భగవద్గీతలోని మనం అవధానం చేయొచ్చా లేదా వేరే గ్రంథాలు వేరే కావ్యాలు అంటే మీరు ఏ గ్రంథాన్ని ఆధారంగా తీసుకొనైనా అవధానం చేయొచ్చు. కాబట్టి మనకు ప్రాచీన పరీక్షా విధానంలో పరీక్ష ఉంది. సంస్థాన్ సిఎస్ సెంట్రల్ సైన్స్క్రిట్ యూనివర్సిటీ వాళ్ళు అఖిల భారతీయ సమారోహంలో ఖచ్చితంగా శలాక పరీక్షను వారు నిర్వహిస్తారు. మన శలాక పరీక్ష ప్రత్యేకత అది. ఒకప్పుడు ఒక గ్రంథాన్ని కంఠస్థం చేస్తే ఆ శలాక అనేటువంటి ఉపకరణం ద్వారా ఆ శలాక పరీక్ష విధానం జరిగేది. కాబట్టి ఆ గ్రంథం యొక్క కంప్లీట్ కమాండింగ్ అనేటువంటిది ఆ విద్యార్థి తెలుసుకునే అవకాశం ఉంటుంది. అందుకని ఆ శలాక పరీక్ష ఇప్పుడు మళ్ళీ పునరుద్ధరిస్తే ఇంకా చాలా బాగుంటుంది. మా గురువు గారు పేరి సూర్యనారాయణ శాస్త్రి గారు అంటే సుబ్బరాయణ గారు వాళ్ళ నాన్నగారు క్లాస్ రూమ్ లోకి వచ్చేసి వ్యాకరణ లఘు సిద్ధాంత కౌముది పుస్తకం ఎప్పుడైతే ఓపెన్ చేస్తారో ఆ రోజు చెప్పేటువంటి పాఠం ఆ పేజ్ ఓపెన్ అయ్యేదంట. ఎందుకు అలా ఓపెన్ అతనిలో ఏమైనా మహత్వం ఉందంటే ఆ పుస్తకం మీద అతనికి ఉన్నటువంటి కమాండింగ్, ఆ గురువు గారికి ఆ పుస్తకం మీద ఉన్నటువంటి కమాండింగ్ అన్నమాట. అంటే ప్రతి పేజీలో ఏముందో వారి మనసులో ఉంది. కాబట్టి ఆ పుస్తకం మీద ఉన్నటువంటి అంత కృషి ఇదంతా మనము ఒక గ్రంథాన్ని కనుక సమగ్రంగా, కాబట్టి ఇక్కడ ఒక భగవద్గీత, ఒక అమరకోశం, ఒక యోగ సూత్రాలు కాదు, ఏ గ్రంథాన్నైనా ఉదాహరణార్థం శబ్దమంజరి, మన బాల్యకాలంలో శబ్దమంజరి చదువుకున్నాం. శబ్దమంజరి చదువుకున్నప్పుడు ఎంత ఆ శబ్దమంజరి యొక్క వైశిష్ట్యం మనకు తెలియకుండా శబ్దమంజరి చదువుకున్నాం. ఇప్పుడు మేము చిన్నప్పుడు అలానే చదువుకునే వాళ్ళం. అప్పట్లో పోటీ పెట్టుకునే వాళ్ళం. అంటే ఒక శలాకా పరీక్షకు రెడీ ఒక శబ్దాన్ని యుస్మత్ శబ్దాన్ని మీరు ఎన్ని నిమిషాల్లో మీరు చదువుతారు, అస్మత్ శబ్దాన్ని మీరు ఎన్ని నిమిషాల్లో చదువుతారు. ఇదంతా బాల్యకాలంలో మనం ప్రయత్నం చేస్తే తద్వారా మనకి ఏంటంటే భవిష్యత్తులో గ్రంథం మీద కమాండింగ్ వస్తుంది. అలాగే ఒక గ్రంథం ఇప్పుడు అమరకోశం ఉంది. అష్టాధ్యాయి జగన్మాత అమరకోశ జగత్పిత అన్నారు. ఏ భాషకు లేని ప్రత్యేకత సంస్కృతానికి ఉంది. మీరు ఏ భాషలోనైనా ఒక డిక్షనరీని కంఠస్థం చేసే అవకాశం లేదు. ఉదాహరణకు తెలుగు భాషను కూడా తీసుకోండి. తెలుగులో మనం ఆంధ్ర నిఘంటువును మనం కంఠస్థం చేయలేం. సంస్కృతంలో కూడా డిక్షనరీని కంఠస్థం చేయలేం. బట్ సంస్కృతంలో మాత్రం డిక్షనరీని కంఠస్థం చేసే అవకాశం ఉంది. అది అమరకోశం. అమరకోశాన్ని కంఠస్థం చేస్తే సంస్కృత వాంగ్మయం మీద మనకు పట్టు వస్తుంది. కాబట్టి అష్టాధ్యాయి జగన్మాత అమరము రాని వానికి నేను అమరను రా అంది అమ్మవారు. కాబట్టి అలాంటి కోశ గ్రంథాన్ని గనక మనం కంఠస్థం చేస్తే సంస్కృత జగత్తులో మీరు ఒక మంచి స్కాలర్ అయిపోతారు. అంటే ఎవరికి ఏం సందేహం వచ్చినా మిమ్మల్ని అడుగుతారు. అంటే ఎందుకు చెప్తున్నా, ఇది అవధానం చేయడానికి ఇది ఒక ప్లాట్ఫామ్ లాగా మనం తీసుకోవాలి. అఖండ పఠనం. ఆ తర్వాత శ్లోక సంఖ్య. శ్లోక సంఖ్య అంటే ఏ అధ్యాయంలో ఎన్ని శ్లోకాలు ఉన్నాయి, ఆ అధ్యాయం యొక్క పేరు, ఆ అధ్యాయం యొక్క వైశిష్ట్యం. ఇది ఒక ప్రక్రియ. అంటే ఏ అధ్యాయంలో ఎన్ని శ్లోకాలు ఉన్నాయి, ఆ అధ్యాయం యొక్క పేరు, ఆ పేరు ఎందుకు పెట్టాల్సి వచ్చింది అనేటువంటి విషయాన్ని చెప్పడం శ్లోక సంఖ్య యొక్క వైశిష్ట్యం. అర్జున విషాద యోగం అన్నారు. అర్జున విషాద యోగం అని ఎందుకు పెట్టాల్సి వచ్చింది పేరు, ఎందుకు విషాదంతో ఆరంభించాడు శ్రీకృష్ణుడు అనేటువంటిది మనకు అక్కడ సందేహం వస్తుంది. తర్వాత అప్రస్తుత ప్రసంగం. వస్తుతః స్మృతి సంబద్ధ అవధానేషు అప్రస్తుత ప్రసంగస్య ఆవశ్యకత నాస్తి. తత్ర అష్ట ప్రక్రియాః భవంతీతి నాస్తి నియమః. ఏతదో ఆదో భవంతః మనసి స్థాపయంతు. ఏకం అవధానం కుర్మః కరణీయం ఇత్యుక్తే తత్ర అష్ట ప్రక్రియాః అవశ్యం భవేయుః ఇది నాస్తి నియమః. తత్ర భవంతః పంచ ప్రక్రియాః స్వీకృత్య అవధానం కర్తుం శక్నువంతి. ప్రక్రియాద్వయం స్వీకృత్య భవంతః అవధానం కర్తుం శక్నువంతి. అంతతో గత్వా భవాన్ స్మృతి సంబద్ధ అవధానం కర్తుం సమర్థః ఇది నిరూపణీయం. తావదేవ. తత్ర అష్ట ప్రక్రియాః భవంతి ఇది నాస్తి నియమః.
परन्तु अत्र किमर्थम् अप्रस्तुतप्रसङ्गः स्थापितः नाम विद्युन्मय चमत्कारमिति मया उक्तं खलु अवधानस्य अवधानं यत्र प्रचलति सम्प्रति लोके केऽपि अवधानमिति कथनेन कोऽपि तत्र न भवति न पश्यति परन्तु एतेषां महोदयनं यथा प्रयासः अस्ति सर्वेपि अवधानकलाविषये जानीयुः तेषां प्रयत्नः तत्र विद्युन्मय चमत्कारम् उत्पादनार्थं तत्र अप्रस्तुतप्रसङ्गः इति प्रक्रिया तत्र संस्थापिता तर्हि अप्रस्तुतप्रसङ्गम् अत्र कथम् उपयोगं कर्तुं शक्नुमः सामान्य अवधानेषु तावत् कवि स्वप्रतिभानुगुणम् अप्रस्तुतप्रसङ्गस्य प्रयोगं करोति उदाहरणार्थं माडुगुल नागमोहन शर्मा गरिकपाटि नरसिंहराव महोदयाः मेडसानि महोदयाः ते किं कुर्वन्ति अप्रस्तुतप्रसङ्गे तावत् बहुविध चमत्कारं जनयन्ति एकवारं गरिकपाటి నరసింహారావు గారిని మహతీలు అడిగారు అయ్యా ఆడవాళ్ళు రెండు జడలు ఎందుకు వేసుకుంటారు పెళ్ళైన తర్వాత ఎందుకు ఒక జడ వేసుకుంటారని అడిగారు అంటే ఆ విద్యున్మయ చమత్కారం చూడండి పెళ్లి కాక మునుపు తల్లిదండ్రుల సంరక్షణలో పెరుగుతారు కాబట్టి రెండు జడలు వేసుకుంటారు పెళ్ళైన తర్వాత భర్త సంరక్షణలో ఉంటారు కాబట్టి ఒక జడ వేసుకుంటారని చెప్పాడు అంటే అక్కడ విద్యున్మయ చమత్కారంతో పాటు వివేచన సారం అనేటువంటిది అక్కడ మనం చూడొచ్చు అలాగే వారిని ఇంకో సందర్భంలో అడిగారు నేటి కాలంలో రామాయణం రంకు అంటున్నారు భారతాన్ని బొంకు అంటున్నారు దీనికి ఎలా మనం తీసుకోవాలి అని అడిగారు దానికి వారి యొక్క చమత్కార అంటే ఆ వివేచనతో కూడినటువంటి సమాధానం అసలు మనకు అందరికి కూడా తెలుగు భాషపై మక్కువ చచ్చిపోయిందండి మనం సరిగా వినడం లేదు ఎందుకు వినడం లేదంటే అది రామాయణం రంకు కాదండి రామాయణం ర్యాంక్ అని చెప్పాడు ఫస్ట్ ర్యాంక్ ఆది కావ్యం కాబట్టి అది భారతం బొంకు కాదండి భారతం బ్యాంక్ అన్నాడు ఎందుకంటే ఎదహస్తి దదన్యత్ర ఎన్నే హాస్తి దతత్వచిత్ అంటే భారతంలో ఏది ఉందో బయట అది ఉందని అంటారు కాబట్టి భారతం బ్యాంకు రామాయణం ర్యాంకు అని చెప్పాడు అలా విద్యున్మయ చమత్కారం ఒకసారి నాగమోహన శర్మని అడిగారు అయ్యా అక్కడ పివి నరసింహారావు ఉంటే పివి అని ఒక అప్రస్తుత ప్రసంగం అడిగితే పివి భారత జాతికి టీవీ అని చెప్పాడు ఓ పివి నువ్వు భారత జాతికి టీవీ అన్నాడు ఆయన ప్రైమ్ మినిస్టర్ అప్పుడు కాబట్టి ఆ యొక్క ఆ సందర్భంలో అతను తీసుకునేటువంటి నిర్ణయము అది మళ్ళీ ఎలా ఉండాలి అంటే రసాభాసకంగా ఉండకూడదు అయ్యా నాకు ఒక శుభలేఖ వచ్చింది ఆ శుభలేఖలో కీర్తిశేషులను ఆశీర్వదించగలరు అని ఉంది ఆ వివాహానికి వెళ్ళమంటారా లేకుంటే విరమించుకోమంటారా అని అడిగారు అయ్యా మీరు తప్పకుండా వెళ్ళి భోజనం చేశారండి ఎందుకు అంటే కీర్తి అమ్మాయి పేరు శేషు అబ్బాయి పేరు అని చెప్పాడు అంటే అక్కడ వారికి స్ఫురించినటువంటి విధానము అలా ఉంటుందన్నమాట మన కీర్తి శేషులు అంటే వేరే అర్థం తీసుకుంటాం అలా ఎన్నో సందర్భాల్లో కూడా మా గురువు గారు శ్రీహర్షమ్మ గారు అని అడిగారు అయ్యా గుడ్డివాడి లక్షణం చెప్పాడంటే గుడ్డివారు కూడా చాలా తెలియవంతురండి గుడ్డోడా దీపం ఎందుకు పెట్టేవారంటే నువ్వు వచ్చి నా మీద పడకుండా అని చెప్పాడంట సమాధానం గుడ్డివాడు ఎందుకు దీపం పెడతాడు ఇంట్లో గుడ్డివాడు కానీ వాడు ఎందుకు తెలియకూడదు గుడ్డోడా దీపం ఎందుకు పెట్టినావు అంటే నువ్వు వచ్చి నా మీద పడకుండా అని చెప్పాడంట సో ఆ యొక్క విద్యున్మయ చమత్కారం అనేటువంటిది అవధానికి అవసరం అందుకని అప్రస్తుత ప్రసంగంలో కూడా వివేచన సారంతో కూడినటువంటి అద్భుతమైనటువంటి చమత్కారం ఉంటేనే ఆ అప్రస్తుత ప్రసంగానికి అందం ఉంటుంది మా గురువు గారిని అడిగారు హల్లో అమితాబ్ బచ్చన్ అని కన్నుగీటి కాలేజ్ అమ్మాయి రమ్మంటావా పొమ్మంటే దురవస్థ రమ్మంటే అస్వస్థ ఏమిటో నీ కర్మ చెప్పుము శ్రీహరి శర్మ అని అడిగారు మా గురువు గారు శ్రీహరి శర్మ గారు అప్పుడు వారు ఇచ్చినటువంటి సమాధానం అబ్బా నేను అమితాబ్ బచ్చన్ అంత ఎత్తైనా లేను అని చెప్పాడు అంతే ఆయన పొట్టి ఆయన అంటే వామన అవుతాం వారు ఏమన్నారంటే అబ్బా నేను అమితాబ్ బచ్చన్ అంత ఎత్తైనా లేను అని సమాధానం అంటే అక్కడ వారికి స్ఫురించినటువంటి విధానం ఇలా ఎంతో అద్భుతంగా ఒక అప్రస్తుత ప్రసంగాన్ని ఒక అవధాన్ని పోషించే విధానం ఇంకో అద్భుతమైనటువంటి మాడుగుల గారిది మమ్మీకి అమ్మకు తేడా ఏంటంటే మీ అందరికీ తెలిసిన పద్యం మమ్మీలో అమృతత్వం ఏది కనరా మా బాబు మాధుర్యము అని అలా అమ్మకు మమ్మీకి తేడా అని చెప్పాడు మరి మనం స్మృతి సంబద్ధ అవధానేషు అప్రస్తుత ప్రసంగస్య ప్రయోగः కథం కర్తుం శక్నుమः एतत्तु सामान्य प्रतिभावधाने तावत् एवं भवति तर्हि स्मृति संबद्धं नाम एकं ग्रन्थ संबद्धं भवति एकस्य ग्रन्थस्य विषये अवधानं वयं कुर्मः तर्हि तत्र कथम् अप्रस्तुत प्रसङ्गस्य प्रयोगः कर्तुं शक्यते इति संशयः आगच्छति तत्र किमपि नास्ति उदाहरणार्थम् इदानीं भगवद्गीतायाम् अवधानं कुर्मः यः अप्रस्तुत प्रसङ्गं करोति तस्मै पूर्वमेव सूचना देया भवान् भगवद्गीता सम्बद्ध विषयान् अप्रस्तुतरूपेण भवान् प्रष्टुं शक्नोति अनावश्यक विषयान् मा वदतु केवलं विद्युन्मय चमत्कारमेव अत्र सभायाम् उपस्थिताः ये प्रेक्षकाः सन्ति तेषां चमत्कार उत्पादनं मया करणीयं तर्हि भगवद्गीता सम्बद्ध प्रश्नानेव
अप्रस्तुतप्रसङ्गेन भवान् प्रष्टुं शक्नोति इति वयम् एवम् उक्त्वा तत्र अप्रस्तुतप्रसङ्गप्रक्रियां कर्तुं शक्नुमः। तत्र यदा अहं बहुत्र अवधानं कृतवान् तत्र तेलुगुभाषायां केचन पृष्टवन्तः, అయ్యా భగవద్గీత అంటేనే అర్జునుడి ఏడుపు భగవద్గీత కదా, బాగుందండి, అర్జునుడి ఏడుపు భగవద్గీత కదా, మరి మమ్మల్ని అందరినీ కూడా ఏడవమంటారా అని అడిగారు. అంటే అర్జునుడు ఏడ్చాడు, మమ్మల్ని అందరినీ ఏడవమంటారంటే అప్పుడు అంటే నాకు తోచిన సమాధానం ఏం చెప్పానంటే, మన ఏడుపు రెండు రకాలండి, నాకు లేదని ఒకటి ఏడుపు, వాడికి ఉందని ఒక ఏడుపు. మన ఏడుపుకు రెండు కారణాలు, నాకు లేదని ఒక ఏడుపు, వాడికి ఉంది అని ఒక ఏడుపు. కానీ మహాత్ముల ఏడుపు మామూలు విషయం కాదు. ఎందుకు మామూలు విషయం కాదు? అర్జునుడు ఏడ్చాడు కాబట్టి భగవద్గీత వచ్చింది, రాముడు ఏడ్చాడు కాబట్టి యోగ వాసిష్టం వచ్చింది, పరీక్షిత్ మహారాజు ఏడ్చాడు కాబట్టి శుకుడు భాగవతం చెప్పాడు. కాబట్టి మహాత్ముల యొక్క విషాదం లోక కళ్యాణం కోసము అని చెప్పాలి. మహాత్మానాం విషాదః లోక కళ్యాణే ఏవ, అర్జునస్య విషాదః భగవద్గీతాయ ఆరంభ. అతః నా దేశం భగవద్గీత, నా దేశం అగ్నిపునీత సీత అంటాడు సినారి గారు. కాబట్టి ఆ భగవద్గీత గ్రంథ సంబద్ధ విషయాన్ అప్రస్తుత ప్రసంగేన పృచ్చతి. అన్యత్ర ఏవం పృష్టవంతః భగవద్గీతాయాం, అంటే భగవద్గీతలో ఎలాంటి ఇప్పుడు వర్ణ వ్యవస్థను చెప్పాడు కదా. నేటి సమాజంలో వర్ణ వ్యవస్థ గురించి మీకు తెలిసినటువంటి విషయం, వర్ణ వ్యవస్థను అలా ఎందుకు చెప్పాల్సి వచ్చింది అంటే, మన వర్ణ వ్యవస్థలో ఒక వైజ్ఞానికం ఉందని నేను ఎక్కడో ఒక ఉపన్యాసంలో విన్నాను. మన వర్ణ వ్యవస్థను కుల వ్యవస్థగా మార్చారు చాలా మంది. బట్ మన వర్ణ వ్యవస్థ సమాజాన్ని సుచారు రూపంగా నడిపించడానికి ఏర్పడినటువంటి వ్యవస్థ. అక్కడ బ్రాహ్మణ క్షత్రియ వైశ్య శూద్రుడు. అక్కడ మనం ఇంగ్లీష్లో కనుక దాన్ని ట్రాన్స్లేషన్ చేసుకుంటే అందులో మనకు విషయం తెలుస్తుంది. అక్కడ మనం బ్రాహ్మణుల్ని టీచర్స్ లాగా తీసుకోవాలి, క్షత్రియుల్ని ప్రొటెక్టర్స్ లాగా తీసుకోవాలి, వైశ్యుల్ని బిజినెస్ మ్యాన్ లాగా తీసుకోవాలి, శూద్రుల్ని ఎంప్లాయీస్ లాగా తీసుకోవాలి. అక్కడ అంతే వర్ణ వ్యవస్థ. వర్ణ వ్యవస్థ వెనకాల ఉన్నటువంటి వైజ్ఞానికత మనం ఇంగ్లీష్లో అప్లై చేసుకుంటే తెలిసిపోతుంది. ఇలా ఇంకా కొన్ని సందర్భాల్లో అప్రస్తుత ప్రసంగం ఎలా అంటే, ఏకత్ర పృష్టవంతః అవధానీయः భవతి తస్య లైసెన్స్ అపేక్షతే వా ఇతి. తత్ర అవధానీయः అస్తి తస్య లైసెన్స్ నాస్తి, సెన్స్ భవతి చేత్ సమీచీనం ఇతి. అవధానీయः భవతి తస్య సెన్స్ భవతి చేత్ సమీచీనం, నామ సమయస్ఫూర్తి భవతి చేత్ తస్య సమీచీనం. एकः अन्यत्र पृष्टवान् समनन्तरं भवान् सीएम भविष्यति किं करोति इति. यदि अहं समनन्तरं सीएम भविष्यामि अवधाने तावत् अप्रस्तुत प्रसङ्गस्य निष्कासनं भवति इति मया उक्तम्. अतः ग्रन्थसम्बद्ध उदाहरणार्थम् इदानीं भगवद्गीतासम्बद्धप्रश्नाः, भगवद्गीतायां बहुविधसंशयाः बहूनां वर्तन्ते. तेषां संशयानां भवान् यः अप्रस्तुत प्रसङ्गं करोति सः यदि पृच्छति चेत् सर्वेषां संशयानां निवारणमपि भवति, अप्रस्तुत प्रसङ्गस्य पूरणमपि तत्र भवति. बहूनां सन्देहः अस्ति खलु, युद्धरङ्गे कथं भगवद्गीतां पाठितवान्, तावान् समयः वर्तते वा, एकः संशयः. युद्धरङ्गे कथम् अर्जुनं यत् प्राप्तवान् सा भीति कीदृशी भीति इति सर्वेषाम् अस्ति. वस्तुतः अर्जुनः यत् प्राप्तवान् सा भीति युद्धरङ्गभीति नास्ति, युद्धसम्बद्ध भीति नास्ति, तद् बन्धुप्रीति, तद् कश्चन मोहः, तद् भीतिः न. एवं रूपेण अस्माभिः तत्र समयानुगुणम् अप्रस्तुत प्रसङ्गस्य एवं तत्र पूरणं कर्तुं शक्नुमः. एवं रूपेण तत्र स्मृतिसम्बद्ध अवधानेषु अष्टप्रक्रियाः गीतावधाने तावत् मया स्वीकृताः. भवन्तः अद्यारभ्य यत्किमपि एकं ग्रन्थम् आदौ तावत् विष्णुसहस्रनामस्तोत्रं स्वीकुर्वन्तु, चिन्ता नास्ति. योगसूत्रं स्वीकुर्वन्तु. यत्र न्यूनश्लोकाः वर्तन्ते, यत्र न्यूनसूत्राणि वर्तन्ते तदेकम् आधाररूपेण स्वीकृत्य यथा एताः प्रक्रियाः मया उक्ताः, अक्षरदर्शनं वा किमपि न, तत्र अन्यः कश्चन उपायः वर्तते. यथा भवन्तः आदौ कण्ठस्थं कुर्वन्ति, श्लोकान् वा सूत्राणि वा, तत्र करणसन्दर्भे तावत् संख्यानुगुणं कुर्वन्ति. तथा अहम् आरम्भे तावत् तथा कृतवान्. उदाहरणार्थं भगवद्गीताम् एकं सम्पूर्ण अध्यायं कण्ठस्थं कुर्वन्तु चेत् यत्र कुत्रापि गच्छन्ति, कोऽपि ज्येष्ठभ्राता तस्य निकटे गच्छन्तु. सः यदि श्लोकान् पृच्छति भवान् तथा मा पृच्छतु, भवान् संख्यानुगुणं पृच्छतु कृपया. तर्हि सः 12 स्वीकृत्य 15 श्लोकः कः, 10 श्लोकः कः इति संख्यानुगुणं सः पृच्छति चेत् भवतां मस्तिष्के ताः संख्याः एवं तत्र निर्दिष्टरूपेण बहुकालं यावत् तिष्ठन्ति. यदा यदा समयः मिलति तदा भवन्तः संख्यानुगुणमेव अभ्यासं कुर्वन्ति चेत्
आगामिनि काले अन्याः प्रक्रियाः वर्तन्ते खलु तासां प्रक्रियाणाम् उपयोगः अत्यन्त सुलभरूपेण एवं भवति सरलरूपेण तर्हि आदौ संख्याविषये दृष्टिं सारयन्तु तत्र योगसूत्राणि वा नो चेत् भगवद्गीता वा नो चेत् शब्दमञ्जरी वा यत्किमपि एकं ग्रन्थं भवन्तः स्वीकुर्वन्ति चेत् तत्र संख्यानुगुणं भवन्तः कण्ठस्थं कुर्वन्तु तेन अत्यन्त सुलभं भवति अग्रे भवन्तः अवधानं कर्तुम् अतः यदा यदा कोऽपि मित्रं मिलति तस्य कृते पृच्छतु भवान् एवं संख्यानुगुणं पृच्छतु यदा ते अनन्तरं यदा भवन्तः कण्ठस्थं कुर्वन्ति तत्र प्रसिद्धपदानि मस्तिष्के स्थापयन्तु उदाहरणार्थं भगवद्गीतायां केचन प्रसिद्धश्लोकाः वर्तन्ते कर्मण्येवाधिकारस्ते वासांसि जातस्य हि ध्रुवो मृत्यु सर्वधर्मान् परित्यज्य तदपि एकं कोड् लाङ्ग्वेज् इति वयं वदामः अत्र संशयः आगच्छति सर् कथं वयं संख्याः कथं मस्तिष्के स्थापयितुं शक्नुमः न भवति खलु संख्या कथं वयं स्थापयामः पूर्वं तावत् अस्माकं मेमोरि लेवल् बहु आसीत् इदानीं मेमोरि लेवल् बहु न्यूनम् अस्ति एकां संख्यां वयम् अवगन्तुमेव तत्र न भवति वयं न शक्नुमः कथमिति तत्र सरिसङ्ख्यलु बेसङ्ख्यलु अंटारु कदा सरिसङ्ख्या एवं 2 4 6 एवं रूपेण नो चेत् 5 10 15 20 तान् श्लोकान् एव किञ्चित् मनसि स्थापयन्तु यतः 15 श्लोकं भवान् जानाति चेत् आटोमेटिकली 14 श्लोकं भवान् ज्ञातुं शक्नोति तदानीं भवतां मनः तत्र गच्छेत् भगवद्गीतायां 12-अध्याये 15 श्लोकः कः नाम यस्मान्नो द्विजते लोको तथा वेगेन तत्र गच्छेत् मनः अतएव चित्तैकाग्रम् अवधानं नाम तदानीं भवतां मनः कथं तद् एतद् आगच्छति स्थिररूपेण भवति नाम बहुवारम् अभ्यासः करणीयः केवलम् अभ्यासः एव नाम तेषां प्रयोगः अपि करणीयः यत्र यत्र मित्राणि भवन्ति नो चेत् बान्धवाः भवन्ति गृहे यदा भवन्तः गच्छन्ति पुस्तकं पाकेट् मध्ये संस्थाप्य भवान् यथा वारं वारं ते पृच्छन्ति चेत् भवतां मस्तिष्के तद् स्थिररूपेण तिष्ठन्ति तदपि एकं प्रक्रिया भवति उदाहरणार्थं तत्र नत्वहं कामये राज्यं न स्वर्गं न पुनर्भवम् इति पृच्छति भगवद्गीतायां कुत्र अस्ति अयं श्लोकः इति पृच्छति भवान् सर्वं 700 श्लोकान् पठति वा नो चेत् स्मरणे आनयति वा कदा भवान् वक्तुं शक्नोति प्रतिदिनं भवान् पारायणं करोति चेत् भगवद्गीतायाम् अयं श्लोकः न वर्तते भवान् सोत्साहेन वक्तुं शक्नोति कदा भवान् वक्तुं शक्नोति नाम प्रतिदिनम् अस्य ग्रन्थस्य भवान् पारायणं करोति चेत् तदानीम् उदाहरणार्थं व्याकरणसूत्रम् आदिरन्तेन सहेत योगसूत्रे कुत्र अस्ति अहं पृच्छामि चेत् ताः वदन्ति वा सर् योगसूत्रे एव नास्ति इति वदन्ति किमर्थं ताः जानन्ति 195 सूत्राणि अवगतवन्तः न वा अतः एकवारं पारायणं नाम सम्पूर्णग्रन्थस्य प्रतिदिनं यदि वयं पारायणं कुर्मः रात्रौ 12 दूरवाणी करोमि चेदपि तः प्रष्टुं वक्तुं शक्नुवन्ति अयं श्लोकः अत्र न वर्तते यदि वर्तते कस्मिन् अध्याये वर्तते भवन्तः सूचयन्ति अतः संख्यानुगुणं भवन्तः एवं तत्र वक्तुं शक्नुवन्ति किमपि भवन्तः किमपि प्रष्टुं शक्नुवन्ति संशयाः सञ्चिते तत्र इदानीं सर् भगवद्गीतायां 18 अध्यायाः सन्ति यदि कश्चन पठितुम् इच्छति तर्हि तस्य रुचि उत्पादनं कथं करणीयं यतोहि साक्षात् प्रथमतारः गच्छामः तस्य रुचिः न भवति तर्हि तत्र कश्चन मार्गः वर्तते वा रुचि उत्पाद्य तस्मिन् मार्गे प्रेरयितुं सत्यं तत्र आरम्भे भगवद्गीतायां यत्र यस्मिन् अध्याये न्यूनश्लोकाः वर्तन्ते उदाहरणार्थं 12-अध्यायः 20 श्लोकाः 15-अध्यायेपि तथैव 20 14-अध्याये 27 श्लोकाः 16-अध्याये 24 श्लोकाः वर्तन्ते अल्प यत्र न्यूनश्लोकाः यत्र वर्तन्ते आदौ तान् अध्यायान् भवन्तः कण्ठस्थीकर्तुं प्रेरयतु तर्हि यदा आगच्छति अनन्तरं तेषां कृते किञ्चित् आशा उत्पादनीया प्रति तत्र शृङ्गगिरौ स्वामिनां निकटे गीता ज्ञानयज्ञ प्राजेक्ट् वर्तते यदि भवान् सम्पूर्ण भगवद्गीतां कण्ठस्थं करोति चेत् तत्र 21,000 रूप्यकाणि दीयन्ते इति एतादृश एवम् उत्साहः कल्पनीयः आदौ तावत् यत्र न्यूनश्लोकाः वर्तन्ते तान् अध्यायान् भवान् कण्ठस्थीकर्तुं प्रेरयितुं शक्नोति अवगतं वा आशा भवति चेत् अवश्यं ते अत एव आशा उत्पादनीया इति सत्यं वा न वा आशानतीर्णा वयमेव तीर्णाः इति वदन्ति खलु अतः अनन्तरं संध्या
न भगवद्गीतायां वा नो चेत् तथा स्मृतिसम्बद्ध अवधानेषु कथम् इति यत्र संशयाः वर्तन्ते भवन्तः प्रष्टुं शक्नुवन्ति। नास्ति, तदेव उक्तवान्, नास्ति तथा नियमः। इतोपि भवती अधिकाः योजयितुं शक्नोति। इतोपि भवती अमरकोशे तावत्तु शताधिकप्रक्रियाः भवती निर्माणं कर्तुं शक्नोति। उदाहरणार्थं भगवद्गीताम् इत्य नूतनप्रक्रियाणां रचना उपविशतु। तत्र भगवद्गीतायाम् एवं रूपेण यकारसम्बद्धश्लोकाः कति वर्तन्ते तत्र एकं नाम योजयतु, अक्षरगणना इति योजयतु, अवगत पदगणना इति योजयतु। उदाहरणार्थं बहुवारं एतद् बहूनि पदानि आगच्छन्ति खलु, उदाहरणार्थं युद्धं वा एतादृशपदानि, तदेकं प्रक्रियारूपेण भवती योजयितुं शक्नोति। नो चेत् अर्जुनस्य कति श्लोकाः, अर्जुनमुखात् कति श्लोकाः निर्गताः एवं रूपेण। नो चेत् एतदपि कृष्णस्य पदमुपयुज्य भगवद्गीतायां कति श्लोकाः वर्तन्ते, अर्जुनस्य कति नामानि वर्तन्ते भगवद्गीतायाम्, एवमपि वक्तुं शक्यते। प्रक्रियाणां निर्माणम् अस्माकम् अस्ति। एतत् मम गुरवः उक्तवन्तः, अतः एवं निर्माणं कृतवान्। भवती अत्र पादपूरणं कर्तुं शक्नोति। अहं पादपूरणं नाम यदि द्वितीयपादं पृच्छामि चेत् भवती सम्पूर्णं श्लोकं पठितुं शक्नुयात्। एवं रूपेण पादपूरणमिति उच्यते तत्। इदानीं सर् तत्र स्तराः सन्ति सर्, नाम बालकस्य स्तरमपि तथैव भवति। बाल्यकाले स्मृतिः सम्यक् भवति, तस्य मध्यमकाले तस्य अवबोधस्तरः सम्यक् भवति, चिन्तनकाले तस्य अवबोधस्तरः भिन्नः भवति। तर्हि तस्मिन् समये छात्रान् नाम इदानीं स्मृतिस्तरः अस्ति, साक्षात् कण्ठस्थी कारयामः सम्यक् भवति सर्। अवबोधचिन्तनस्तरे तान् कथं नाम वयं तद् भगवद्गीतां तर्हि यदि बाल्यकाले सः इदानीम् अहं सप्तमी कक्षायाम् आरम्भं कृतवान्। तथा आरम्भे 12-15 अस्माकं देवालये काम्पिटिशन् आसीत्, तत्र कण्ठस्थं कृतवान्। मम ज्येष्ठभ्राता वेणु इति अग्रज आशाम् उत्पादितवान्, टीवी मध्ये प्रोग्राम् कारयामि इति। वर्षत्रयं स्वीकृतं, मध्ये विरामः अपि वर्तन्ते। सः यथा उक्तवान् तत्र 95 एप्रिल् मासे दूरदर्शन मध्ये मम प्रोग्राम् आगतं, सः कारितवान् अपि। तदानीं टीवी मध्ये प्रोग्राम् नाम बहु हैलैट् आसीत् तथा। तर्हि बाल्यकाले यदि कण्ठस्थं कुर्वन्ति चेत् चिन्तनस्तरे ते स्वयं यत्र कुत्रापि स्वयम् अवगन्तुं शक्नुवन्ति। आदौ तावत् कण्ठस्थं तु अवश्यम् अस्माभिः करणीयं, यत्किमपि भवतु। अत एव अस्माकं गुरवः, इदानीं मम गुरवः अभिज्ञानशाकुन्तलम् अदृष्ट्वा पाठयन्ति। किमर्थं नाम ते तथा तदानीं वाहनव्यवस्था नासीत्, ते कथयन्ति स्म, गृहात् यदि बहिरागच्छन्ति विद्यालयं गन्तुं वागर्थाविव सम्पृक्तौ इति आरम्भं कृत्वा 5 सर्गान् समाप्य तत्र विद्यालयं प्रति प्राप्नुवन्ति स्म। तदानीं तथा तेषाम् अभ्यासः आसीत्। अतः यत् वयं कण्ठस्थं कुर्मः, इदानीं एषा अमरकोशं कण्ठस्थं कृतवती, पारायणम् इति सा न करिष्यति, अग्रे एवं गच्छति तद् विस्मरणम् अवश्यं भवति। 6th-7th क्लास् आरभ्य आश्रमपाठशालायाम् अवधानं कृतवती। इदानीं पारायणं नास्ति इति तत्तु अत्यन्त प्रधान उपायः मैडम् अस्माकं तत्र अस्माकं ऋषयः तदेव पारायणविधि एक्सलेण्ट् एक्साम्पल्। इदानीम् अहं तत्र गर्वेण वदामि, प्रतिदिनम् एकम् अध्यायं करोमि, तेन कारणेन इदानीं मम मस्तिष्के भगवद्गीता वर्तते। स्पर्धासु सर्वत्र प्रथमा प्राप्तवती, सर्टिफिकेट् आगतं तत्र सर्वं। इदानीं मैडम नूतनम् अवधानं प्राक्टिस् कुर्वन्ति। मैडम ज्योति मैडम इदानीं नूतनम् अवधानं प्राक्टिस् कुर्वन्ति, प्रतिदिनं मौनव्रत 1 hour एव, तदपि अवधानं खलु 2 hours मौन अवधानं। द्वितीयमपि अवधानम् अस्ति, प्रतिदिनं प्रातः तेलुगु कविता तत्र अवधानं कला खलु, तत्रापि अवधानम् अस्ति। तदर्थं तासां कृते स्वागतं सुस्वागतं, धन्यवादः। भवन्तः अवधानिनः, अहम् इदानीं प्रस्तुतप्रसङ्गत्वेन पृच्छामि। अयि भो, किं श्रीमद्भगवद्गीतायाम् अर्जुनस्य डेट् आफ् बर्त् वर्तते? डेट् आफ् बर्त् इति तत्र चमत्काररूपेण वदति, बहूनि मे व्यतीतानि जन्मानि तव चार्जुन, तान्यहं वेदि सर्वाणि न त्वं वेदि परन्तप इति सामान्यरूपेण वदन्ति। बहूनि मे इति मे मास इति वदन्ति, परन्तु तत्र शास्त्रीयदृष्ट्या पश्यामः चेत् तदानीम् अर्जुनस्य वयः 82 इति वदन्ति, श्रीकृष्णस्य वयः 87 युद्धसमये तावत् कार्तिक बहुल अमावास्या। तर्हि 82 वयसि युद्धं कृतवान् वा अर्जुन? सर् भवन्तः वदन्तु। अर्जुनं प्रति कृष्ण वदति, जन्मनि तव 4 जून्। 4 जून् हो एतत् 4 जून् 4 जून्
4 जून जन्मानि तव चार्जुन तदेव सर अपरं भवतो जन्म कथं जन्म 4 जून 4 जून सर कुत्र पुस्तके पठितवान् तदानीं तु 82 87 इति तेषां वयः 82 वयसि युद्ध नाम तत्र केवलं श्लेषरूपेण सत्यं सत्यं परन्तु प्रतीयमानार्थः 22 वयसि एतत् यथा क्रीडति तथैव सः अपि कृष्णस्य वयः न नासाद्वारा पितामहः भीष्मस्य एव नासाद्वारा निरूपितं कुत्रापि अहं पठितवान् तदानीं युद्धसमये तावत् एतस्य तत्र 87 अर्जुनस्य 82 इति कुत्रापि अहं पठितं स्पष्टं न जानामि परन्तु कुत्रापि पठितमस्ति एकः छात्रः प्रष्टुं शक्नोति इत्युक्ते यदि डेट् आफ् बर्त् ज्ञातुम् इच्छन्ति तर्हि किमपि एकम् ऐडिया दत्तवान् मम कृते 100 श्लोकाः सन्ति 100 श्लोकाः तदनन्तरं डेट् आफ् बर्त् किमपि कृत्वा आटोमेटिक् डेट् आफ् बर्त् आगमिष्यति AI अस्ति खलु सर किमस्ति न तत् अत्र एव भगवद्गीतायां श्लोकाः सन्ति खलु तत्र इन्क्लूडिङ्ग् कृत्वा डेट् आफ् बर्त् किमपि साक्षात् एव आगच्छति डेट् आफ् बर्त् यथा वयम् अङ्कमाध्यमेन कुर्मः तथा न तत् श्लोकसङ्ख्या योजनं कृत्वा एव मया विस्मृतम् अद्य दूरवाणीं कृतवान् तस्य कृते परन्तु सः न उद्घाटितवान् अवधानं करोतु स्मरणं भवति डेट् आफ् बर्त् आगच्छति आटोमेटिक् अनन्तरं भगवद्गीता तत्र समयः अपि सर्वेपि चिन्ता एकत्र युद्धवातावरणं विद्यते तर्हि कथं तत्र सम्भवः जातः नाम कथं भगवद्गीतां पाठितवान् इति तत्र 20 निमेषात्मकः कालः तत्र अर्जुनस्य कृते श्रीकृष्णेन उपदेशं दत्तं तत्र 20 निमेषात्मकः कालः एव तद् यथा तैः उक्तं तद् व्यासभगवान् तत्र विशदीकृतं 700 श्लोकेषु तत्र 20 निमेषात्मकः कालः स्वीकृतः एवम् एकः प्रश्नः भवताम् अप्रस्तुतप्रसङ्गः विद्यते खलु कश्चन पृच्छकः भवताम् अवधानस्य प्रतिबन्धकं करोति अयमेव विषयः सत्यं मम प्रश्नः अस्ति तस्यापि प्रश्नस्य समाधानं देयं तेन सह भवद्भिः श्वविषये अपि अवधानं देयं भवति खलु तर्हि तत्र बुद्धेः कार्यं कथं भवति भवतां प्रसङ्गे वदन्तु इति प्रश्नः तदेव नाम संज्ञानात्मकपक्षस्य विवरणमेव मम अपेक्षा तदेव अस्माकं तत्र यदा सः पृच्छकः यदि अक्षरदर्शनं वा एकं प्रश्नं पृच्छति तदानीं तत्र चिन्तयन् भवति अवधानी महोदयः तदानीम् अन्यः अप्रस्तुतप्रसङ्गस्य समयनिर्धारणं न भवति यदा कदापि यत्र कुत्रापि सः प्रवेष्टुं शक्नोति तर्हि अवधानस्य तस्य चित्तस्य एकाग्रतायाः भङ्गं कर्तुं सः यत्किमपि प्रश्नं पृच्छति परन्तु तस्य प्रश्नस्य उपरि अधिकं ध्यानम् अस्माभिः न देयं श्रुत्वा मनसि तावत् अत्र गणना अस्माभिः करणीया सः कं पृष्टवान् किन्तु कुत्र पृष्टवान् कस्मिन् अध्याये कः श्लोकः इति तत्र मनः एवं स्थापनीयम् अप्रस्तुतप्रसङ्गः यत् प्रश्नं पृष्टवान् तत्र तदेव विद्युन्मय चमत्कारयुक्तं समाधानं भवन्तः यच्छन्तु साक्षात् प्रश्नस्य साक्षात् उत्तरं दातुम् आवश्यकता नास्ति सः तस्य मनसि अन्यत् उत्तरं भवति परन्तु भवान् तावत् तस्य प्रश्नस्य तात्कालिक समाधानं ददातु परन्तु मनसि तावत् तस्य विषये चिन्तनं स्यात् यः यत् पृष्टवान् तत्र एकं टेक्निक् अस्ति तद् किञ्चित् समयम् इतोपि भवन्तः स्वीकर्तुं यः पृच्छकः प्रश्नं पृष्टवान् पुनरेकवारं तं प्रचोदयतु पुनरेकवारं भवान् पृच्छतु इति तत् अभ्यन्तरे इतोपि महान् समयः लभ्यते पञ्चमोऽध्याये पञ्चमश्लोके तृतीयपादे तृतीयाक्षरं किम् इति सः पृच्छति पुनरेकवारं सः पृच्छति भवान् जानाति तथापि किञ्चित् एवं वयं कुर्मः तदभ्यन्तरे तद् अतः बहु विचिन्त्य मनसि तस्य प्रश्नस्य उत्तरं कन्फर्म् कृत्वा अनन्तरं बहिः प्रकटनीयं नो चेत् भवन्तः एकवारं बहिः एवम् आगच्छति उत्तरं यदि अशुद्धं भवति चेत् रसाभासः भवति तत्तु मनसि एवम् अवश्यं स्थापनीयम् द्वित्रिवारं ममापि एवं जातमस्ति परन्तु सर्वेपि तथा न करणीयं वस्तुतः अतः अप्रस्तुतप्रसङ्गस्य यत्किमपि उत्तरं भवन्तः यच्छन्तु एकवारं तत्र तैः पृष्टमस्ति पुस्तकः तस्य किम् इत्युक्ते भवान् एकवारम् अहं टी-शर्ट् जीन्स् धृत्वा अवधानं कृतवान् भवान् तत्र युवकः इदानीमपि युवकः इति कथ्यते परन्तु इदानीं युवकः अस्मि न जाने मम सन्देहः परन्तु भवान् तत् जीन्स् धृत्वा अवधानं कुर्वन् अस्ति ఏదత్తు అత్యంత ప్రాచీన కళ ఉంది ఇది చాలా ప్రాచీనమైనటువంటి కళ మరి మిమ్మల్ని ప్రాచీనులు అనుకోమంటారా లేకుంటే నవీనులు అనుకోమంటారా మోడర్న్ గా అనుకోమంటారా లేకుంటే మీరు ప్రాచీన చేసేదేమో చాలా ప్రాచీనమైనటువంటి ప్రక్రియ మీ వేషధారణ మాత్రం జీన్స్ వేసుకున్నారు టీ-షర్ట్ వేసుకున్నారు ఏంటి మీ ఉద్దేశం ఏంటి అన్నారు అప్పుడు మనం ఏం సమాధానం చెప్తాం
అప్పుడు నాకు కొంచెం అతని సమాధానం వేరే కావచ్చు. అప్పుడు నేను చెప్పింది వస్త్రం ఆధునికమైన వాక్కు ప్రాచీనంగా ఉండాలని చెప్పాను. అక్కడ వచ్చే మనకు స్ఫురించిన సమాధానం వస్త్రం ఆధునికం వా భవతు వాక్కు ప్రాచీనం స్యాత్ ఇది మయా ఉక్తం. జీన్స్ ధృతవాన్ పరంతు మమ భారతీయ జీన్స్ వర్తతే ఇది అహం తదపి ఉత్తరం దాతుం శక్నుమః వయం తత్ర సమయ తదేవ విద్యున్మయ చమత్కార परंतु अंततो गत्वा साक्षात् प्रश्नस्य उत्तरम् अस्माभिः अवश्यं तत्र देयम्. सार उक्तवन्तः अवधानं तु चित्त एकाग्रता रूपेण कर्तव्यम्. परन्तु यदा एकः जनः एकः छात्रः पृच्छति भगवद्गीतायाः 10 अध्यायस्य 4 श्लोकः तर्हि चित्त एकाग्रता तस्मिन् समये न भवति. चित्त स्पीडिली गच्छति तावत् पर्यन्तं प्रथम द्वितीय तृतीय चतुर्थ पंचम षष्ठ दशम पर्यन्तं गच्छति. 1 by 1 गच्छति वा साक्षात् गच्छति. सर तदेव यदा कदापि उदाहरणार्थं सेकेंड चाप्टर मध्ये 47 श्लोके पृच्छति समनन्तरं झटिति अहम् उत्तरं दातुं शक्नोमि. यतः प्रसिद्धश्लोकः कर्मण्येवाधिकारस्ति. यदि स एव पृच्छकः द्वितीयाध्याये तत्र 50 श्लोकः इति पृच्छति किञ्चित् चिन्तनं तत् समयः मया स्वीक्रियते तत्र. परन्तु क्रमशः न अहं 30-40 श्लोकात् अयम् आरम्भं करोमि. तर्हि अत्र चित्त स्पीडिली अपि कार्यं करोति शनैः शनैः अपि कार्यं करोति इति वक्तव्यमस्ति. तर्हि चित्तस्य कार्यद्वयं शनैः शनैः अवधानं स्पीडिली अपि करिष्यन्ति अवधानं स्लोली अपि करिष्यन्ति. एवं खलु అవధానమపి భవతి వ్యవధానమపి భవతి. ఇంకా ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే కస్యాపి నామ భవతాం ఇత్ర రుచిः अस्ति रघुवंशे वा कुमारसम्भवं वा एकं सर्गं स्वीकुर्वन्तु चिन्ता नास्ति. यत्र न्यूनश्लोकाः सन्ति नो चेत् अमरकोशं बेस्ट्. अमरकोशपठनेन स्वामी कार्यं स्वकार्यम्. एकम् अवधानं कर्तुं शक्नुमः. संस्कृत डिक्षनरी अस्माकं मस्तिष्के चिरस्थायिरूपेण तिष्ठति अमरकोशं पठन्ति चेत्. अमरकोशं वस्तुतः अस्माकं पाठ्यक्रमे तद् अवश्यं स्थापनीयं. 6th 7th 8th स्टाण्डर्ड् मध्ये अमरकोशं स्थापनीयम्. इदानीं न स्थापयन्ति. तथा यदि काण्डत्रयं वयं कण्ठस्थं कुर्मः तर्हि समीचीनं भवति. तदेव अभिज्ञविषये तदेव उक्तवान्. सा अग्रे अवश्यम् अवधानं करिष्यति. यदा वयम् आरम्भं कुर्मः पाठयितुं 10 दिनपर्यन्तम् आगच्छति अनन्तरं न आगच्छति. तदेव अत एव भवती नित्यकर्मसु स्थापयतु. तत्तु मयापि अतएव कक्षायामपि वदामि छात्राणां वोकाबुलरी वर्धयितुम् अहम् एकं टेक्निक् वदामि छात्राणां कृते. भवन्तः वोकाबुलरी वर्धयितुं किमपि मा कुर्वन्तु. प्रतिदिनम् एकं नूतनं पदं तद् इंग्लिश् वा संस्कृतं वा. परन्तु మనకు చాలా ఆవేశం ఎక్కువ. తరి వయం కిం కుర్మః నేను ఈ రోజు నుంచి 10 పదాలు నేర్చుకుంటామంటాం. అది 10 రోజులు కూడా కంటిన్యూ కాదు. प्रतिदिनम् एकं पदम्. एकस्मिन् वर्षे 365 वर्ड्स् वयं ज्ञातुं शक्नुमः. परन्तु एकं पदं वयं नूतनपदं ज्ञातुं न शक्नुमः. नाम तत् प्रयत्नं न कुर्मः. अतः नित्यकर्मसु यदि वयं भवति स्थापयति चेत् अवश्यं तद् चिरस्थायिरूपेण तिष्ठति. इदानीं कोम्पेल्ला शिवकुमार तस्यापि सा एव समस्या. सापि तद् सर्व विस्मरणं जायमानम् अस्ति इति. पाठयितुं छात्राः एव न आगच्छन्ति. तत्तु ये इच्छया आगच्छन्ति तानेव भवती चिनोतु. सत्यम् एतत्. परन्तु केचन भवन्ति అవధాన मध्ये सर्टिफिकेट कोर्स 3 months कोर्स स्थाप्यते चेत् वरं भवति. तदेव इदानीं महोदयेन माशापि तदेव अस्ति मैडम्. अवधानकलायाः पुनरुद्धारणं करणीयं. डिमाण्ड् न क्रियते चेत् किमपि न कुर्मः. डिमाण्ड् क्रियते चेत् सर एकवारं भवन्तः तत् कोर्स् कुलपति महोदयेन कृते उपस्थापयामः सर. डिस्टेन्स् आल्रेडी अस्माकम् अप्रूवल् आगतं. गतसप्ताहे आगतं सर. तत्र सर्टिफिकेट् कोर्स् रूपेण किमपि स्थापयामः चेत् तदर्थं किञ्चित् करिकुलं फ्रेम् మీరు శబ్ద మంజరిలో కూడా అవధానం చేయొచ్చు. అవధానం అనేది ఒక గ్రంథానికి విష్ణు సహస్రనామ సూత్రం ఉంది. 108 శ్లోకాలు ఉన్నాయి. ఒకసారి నేర్చుకోవడం తస్మిన్ అవధానం ఆలు ఆరంభः करणीयः. एकं ग्रन्थं स्वीकरोतु. समीचीनं खलु तत् तत्र भवान् सम्यक् अभ्यासं करोतु. तेन विषयस्य अपि कमाण्डिङ्ग् भवति. एवम् अग्रे भवतः एकं नूतनं कौशलं भवति खलु. एषः वेदान्ते इदानीं गोवर्धन् महोदय योगविभागस्य योगसूत्रे अवधानं कृतवान्. तस्य अग्रे तस्य उपयोगः भवति खलु. प्रतिदिनं सूत्राणि 5 सूत्राणि वा एकसूत्रं स्वीकरोतु तावदेव. यदि भवान् सर्वं कण्ठस्थं कृत्वा आगच्छति चेत् एवं प्रक्रियानुगुणं वयमेव स्वयम् उपविश्य कर्तुं शक्नुमः. मम आवश्यकता अपि नास्ति. भवान् स्वयं कर्तुं शक्नोति. तत्र
और कुछ जिज्ञासा है योग वाले? समापयामः। ఇప్పుడు అదే పెట్టాం ఒక 5 minutes కార్యక్రమం క్లోజ్ చేసి మీకు చెప్తాను. కోర్స్ లాగా స్టార్ట్ చేయండి అమ్మ, అప్పుడు హ్యాపీగా ఉంటుంది. ఎందుకంటే ఇలా చెప్పాడు ముఖ్యం కాదు, అవుట్పుట్ లో ఎంత తీసుకొని వచ్చి స్టేజ్ పైన వీళ్ళ దగ్గర చెప్పిస్తే. అదే మేడం, ఎవరన్నా అలా వస్తే ఖచ్చితంగా అవుతుంది. వాళ్ళు రారు, లెక్క రావాలి. నెక్స్ట్ అవధానంలోకి ఇక్కడ నుంచి తయారు చేయించిన వాళ్ళు అక్కడ కూర్చొని చెప్పాలి. तर्हि एतद् अवकाशं दत्तवद्भ्यः आचार्य सम्पदानन्दमिश्रमहोदयेभ्यः एवम् अस्माकं कुलपतिमहोदयेभ्यः आर्द्रान् धन्यवादान् व्याहरामि। एवमेव अस्मिन् सत्रे सञ्चालकरूपेण समागताः सन्ति मम मित्रमणयः डॉक्टर तपन् गडै महोदयेभ्यः, तेभ्यः अपि अहं धन्यवादान् व्याहृत्य विरमामि। अस्य कार्यक्रमस्य ये भवन्ति अद्यतनसत्रस्य मुख्याः आचार्याः सच्चिदानन्दमूर्तिमहोदयाः, तेषां कृते किं तेषां विषये अहं तु प्रथमे उक्तवान्, किं वा वदामि, अवधानं सामान्यं न भवति। चित्त एकाग्रता, अहं योग अध्यापकः अस्मि, परन्तु मम चित्त चञ्चलमस्ति। एते तु सामान्याः न भवन्ति। चित्त एकाग्रतामपि पालयन्ति, चले चित्ते चलं वातं, निश्चले निश्चलं तथा इति श्लोकः अस्ति। वायु नियन्त्रणमपि कुर्वन्ति, चित्त नियन्त्रणमपि कुर्वन्ति। तर्हि अवधानकला सामान्यकला न भवति। एतेषां ये संयोजकाः भवन्ति, चिन्तनं पश्यन्ति। विश्वविद्यालयः अस्ति, एतावत् पर्यन्तम् अवधान ये कुर्वन्ति ते अपि विश्वविद्यालये सन्ति, परन्तु सम्पदानन्दमिश्र महाभागाः अयं विषयं परिकल्पितवन्तः जे एवमेव प्रकारेण यदि अवधान विषयं नीत्वा वयम् एवं चर्चासत्रं वा सम्मेलनं वा यदि वयं करिष्यामः, आ भारतवर्षे आ विश्वे यदि कुत्रापि एवं सन्ति के अपि आगत्य कला प्रदर्शनं करिष्यन्ति, चिन्तनं पश्यन्तु, नूतनं चिन्तनम्। एवं चिन्तनं सामान्यं चिन्तनं न भवति, सामान्यजनः अपि कर्तुं न शक्यते एवं चिन्तनं। तदर्थं तेषां कृते अशेष धन्यवादाः। एवमेव प्रकारेण अस्माकं विश्वविद्यालये अपि अवधान संगम 3, 4, 5, 6 यावत् पर्यन्तं भवति, तावत् पर्यन्तं भवन्तः आगत्य कुर्वन्तु इति अस्माकं निवेदनम्। अस्माकं सर्वोपरि सन्ति अस्माकं चिन्तन कर्तुः अस्माकं कुलपतयः आचार्याः JSR कृष्णमूर्ति महोदयाः, तेषामपि अनुमत्या अयं कार्यक्रमः अत्र एव प्रचलति, अग्रे अपि प्रचलिष्यति। किमर्थं ते कवयः भवन्ति, कवयः अपि अवधानिनः भवन्ति। विना अवधानं कवयः कदापि न भविष्यन्ति। तदर्थं ते अपि अवधानिनः, तदर्थम् अवधानम् एवं भवतु इति तेषां चिन्तनम्। एतस्मात् कारणात् तेषां कृते अपि कार्यक्रमपक्षतः अशेषः कोटिशः प्रणामान् धन्यवादांश्च वितनोमि। अत्र ये मुख्याः सन्ति सच्चिदानन्दमूर्ति महाभागाः, तेषां कृते अपि कोटिशः प्रणामान् धन्यवादान् च वितरीय, अन्ये ये कार्यक्रम सहसंयोजकाः, अनन्तरं ये सन्ति चित्रकारकाः अस्माकम् अवधानिनः, तेषां कृते सांख्ययोग विभागाध्यक्षाः डॉक्टर D ज्योति महाभागाः, तासां कृते छात्राः देवो भव इति अस्ति। इदानीम् आचार्य देवो भव, अतिथि देवो भव, परन्तु छात्रदेवो भव इति नियमः अस्ति। किमर्थम् छात्राः यदि न सन्ति अध्यापकाः किं करिष्यन्ति? तर्हि अध्यापकानां निकटे अध्यापक स्वयं गुरु ब्रह्मा गुरु विष्णु इति। तर्हि गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर, तर्हि छात्राः अपि देवाः खलु। तदर्थं तेषां कृते अपि धन्यवादान् वितृज्य विरमामि। जयतु भारतं, जयतु संस्कृतं, जयतु अवधान संगमम्। ఈ కార్యక్రమంలో చివరిగా సత్యనారాయణ గారు వారికి మీరేమైనా సలహాలు ఇవ్వాలి అనుకుంటే వారు అడుగుతున్నారు, మీ ఛాత్ర సమూహం నుండి, అంటే వారికి ఇంకా ఏ రకంగా కూడా వారు ఇంకా పెయింటింగ్ వేయొచ్చు, మీకు ఏమన్నా చెప్పాలి అనిపిస్తే చెప్పండి. అలాగే ఈ కార్యక్రమానికి విచ్చేసి చాలాసేపు ఓపిక కూర్చున్న
మా అందరికి ఫేవరెట్ మేడం గారు అయినటువంటి జ్యోతి మేడం గారికి మరొకసారి ధన్యవాదాలు మేడం కార్యక్రమం తరపు నుంచి. సార్ ఎవరైనా సంధ్య ఎవరైనా తత్ర ये चित्रकलां प्रदर्शितवन्तः ते पृच्छन्ति भवन्तः नूतन परामर्शम् इच्छन्ति चेत् तदनुगुणमपि सः एवम् अग्रे रेडी भवामि. ఎవరు చెప్పారు రూపభేదం ప్రమాణాన్ని భావలావణ్య యోజనం సాదృశ్యం వర్ణికాపనం లైను కలరు వాల్యూ ప్లేస్ స్పేస్ ఈ విధంగా ఒక గీత ముందు నేర్చుకోవాలి. ఆ గీతకు ఒక రంగు ఒకటి తెలియాలి. అది ఎక్కడ వేస్తున్నావు అనేది ఆలోచన ఉండాలి. పలక మీద వేస్తున్నావా, పేపర్ మీద వేస్తున్నావా, ఇసుకలో వేస్తున్నావా అనేది తెలియాలి. అదే అన్నమాట లైను కలరు వాల్యూ ప్లేస్ స్పేస్ వాటి మీద బేస్ అయ్యి మొత్తం ప్రపంచం అంతా ఆర్ట్ మీద ఆధారపడింది. దీని మీద అంచేత ముందు మేము గీతతో ప్రారంభిస్తాం. స్ట్రెయిట్ లైన్ కావాలి, రౌండ్ వేయగలిగి ఉండాలి, అట్లాగే కర్వ్స్ వేయగలిగి ఉండాలి. వాటిలోంచి బొమ్మలు తీసుకురావాలి. ఒక లైన్ వేస్తే ఒకటి స్క్వేర్ చేస్తారు, ట్రయాంగిల్ వేస్తారు. అట్లాగే రౌండ్ వేస్తే హెడ్ అవుతుంది, చంద్రుడు అవుతాడు. ఆ విధంగా ఈ రౌండ్ స్ట్రెయిట్ లైన్ ఇవి రెండు ప్రాక్టీస్ చేస్తే చాలు కరెక్ట్గా ఆర్ట్ వచ్చేస్తుంది. स्कूल में भी वही पहले लाइन सिखाते हैं, फिर राउंड सिखाते हैं. स्कूल लाइफ में भी वही सिखाते हैं ना. ये जो अवधान कला बचपन में शिशुओं के लिए मुझे लग रहा है और कोई जिसका ज्ञान है जो याद रख सकता है आगे जाकर उनके लिए ही है. जो 4-5 साल बच्चे के लिए, 6 साल बच्चे के लिए नहीं है. अपने 10 ईयर से जो कि याद रख सकता है बात उनके लिए सही होगा. छोटे बच्चे के लिए ये तकलीफ है, आगे जाकर भूल जाए, इतना कैप्चर नहीं कर पाएंगे. गौरना बालिकाओं को तो कोई समस्या नहीं. సరే సరే ఎవరు అందరూ సర్వే భవంతు సుఖినః సర్వే సంతు